कांता सम्मिश्रदेहो यविषयमनसाय पुरस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नम् जगदपितनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु समस्तामसीतिमीशः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सद्य शब्दरत्नग्रन्थः पठनीयः। तत्र यः अन्ते लिङ्गविशिष्टपरिभाषा विषये अस्माभिः चिन्त्यमानमस्ति तदेव सन्निहितत्वात् प्रथमं ह्यस्तनमनोरमाग्रन्थस्य शब्दरत्नं पठित्वा अनन्तरं कृत्तधितसमासाश्च इति सूत्रे यः शब्दरत्नग्रन्थः वर्तते तत्र वयं प्रविशामः। ह्यस्तनविषयः मनोरमाविषयः बुद्धिस्थः अस्ति वा? तेन एकः अंशः प्रतिज्ञातः। कः अंशः प्रतिज्ञातः? समासस्य उत्तरपदस्य अवयवः इति विचारः मध्ये बहुगोमत्कः। इदानीं ज्ञापग्रहणेन एकवारं मनोरमाग्रन्थं संक्षेपतः स्मारयामि। तत्र ज्ञापग्रहणं किमर्थं? ज्ञापग्रहणेन कश्चन अंशः ज्ञाप्यते इति कौमुद्याम् उक्तं। ज्ञाभ्यां तद्धितोत्पत्तिः ज्ञापन्तात् तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राक् तद्धितोत्पत्तिर्मा भूत् इत्येतदर्थम्। एवं नियमे स्वीक्रियमाणे एकत्र दोषः आपादितः। किं? बहुगोमत्का इति न सिद्ध्यति, बहुगोमतीका इत्येव स्यात्, अपेक्षते च बहुगोमत्का। अतः भवदीय नियमानुसारेण एकस्मिन् लक्ष्ये नाम बहुगोमत्का इत्यस्मिन् लक्ष्ये दोषः आयाति इति कृत्वा उक्तः नियमः न समीचीनः इति शङ्का। बहुगोमत्का इति न सिद्ध्यति इत्यस्य को अर्थः? उक्तः नियमः न समीचीनः इत्यत्रैव पर्यवस्यति इति कृत्वा उक्तः नियमः ज्ञापग्रहणेन एतादृश ज्ञापनं न कर्तव्यम् इति आक्षेपः मनोरमाकरेण कृतः। पृच्छतु, किं वदसि? पुनः एकवारं वक्तव्यं। किं वक्तव्यम्? इदानीं ज्ञापग्रहणं कौमुद्यां तस्मैव ददातु, तेनैव वाचयामि। कौमुद्यां ज्ञापग्रहणं किमर्थम् इत्युक्तम्? ज्ञापग्रहणं व्यर्थं सत् किं ज्ञापयति? सम्पूर्णां पङ्क्तिं वदतु। ज्ञापन्तात् तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राङ् मा भूत् इत्यस्य को अर्थः? अन्तरङ्गोऽपि तद्धितप्रत्ययः पूर्वं न भवति। पूर्वं स्त्रीप्रत्यय एव भवति। ज्ञाप् ज्ञि आप् एव एतौ यौ स्त्रीप्रत्ययौ तावेव पूर्वं भवतः अनन्तरं तद्धितप्रत्ययः कर्तव्यः। तेन लोहिनिका लोहितिका आर्यिका आर्यका इति रूपद्वयसिद्धिः प्रयोजनम् उक्तम्। येन हेतुना इदमुक्तं तेनैव हेतुना बहुगोमतीका इत्येव स्यात्। पूर्वं स्त्रीप्रत्ययः अनन्तरं कप्रत्ययः स्यात् तद्धितप्रत्ययः। इष्यते तु बहुगोमत्का इति। इदं कथम् इति पृष्टम्। बहुगोमत्का इति बहवः गोमन्तः यस्यां शालायां बहुगोमत् शब्दः अन्यपदार्थगतस्त्रीत्वं वर्तते। तदा तत्र ज्ञीप्रत्ययोऽपि प्राप्तः एवं समासान्तः कप्रत्ययोऽपि प्राप्तः। किं पूर्वं कर्तव्यं? भवदुक्तनियमानुसारेण ज्ञीवेव पूर्वं कर्तव्यः अनन्तरं कप्रत्ययः कर्तव्यः। तर्हि रूपं किं स्यात्? गोदीका इत्येव स्यात्। इष्यते तु किं? बहुगोमत्कः। परन्तु पूर्वं कप् मया तु सामान्य अयं नियमो नास्ति चेत् अहं किं करोमि? अन्तरङ्गत्वात् पूर्वं कपं करोमि अनन्तरं स्त्रीप्रत्ययकार्यं करोमि इति स्थितिरस्ति। परन्तु तादृशस्थितिः भवता तु वारिता। पूर्वम् अन्तरङ्गोऽपि तद्धितप्रत्ययः न कर्तव्यः। पूर्वं बहिरङ्गोऽपि स्त्रीप्रत्यय एव पूर्वं कर्तव्यः इत्युक्तं। तर्हि बहुगोमतीका इत्येव प्राप्नोति तन्नेष्यते खलु इति स्वयं मनोरमाकार एव स्वकीयनियमस्य उपरि प्रश्नमकरोत्। तत्र किं समाधानम् अवोचत् इत्युक्तौ किम् उक्तवान्? मनोरमाकारः किं समाधानम् उक्तवान्?
अलौकिकविग्रहवाक्ये समास अकृते एव समासे मया किं क्रियते स्त्रीत्वं कदा आगच्छति समासे कृते अन्यपदार्थे निश्चिते अन्यपदार्थगतं स्त्रीत्वम् आधारीकृत्य ङीप्रत्ययः प्राप्नोति मया तु किं क्रियते समासात् प्रागेव समासार्थं यद्वाक्यम् अलौकिकविग्रहवाक्यं तस्मिन् वाक्ये तु स्त्रीत्वस्य प्रसक्तिर्नास्ति कुतः कुतः तत्र स्त्रीत्वस्य प्रसक्तिरेव नास्ति कृते एव समासे अन्यपदार्थनिश्चयः अन्यपदार्थगतस्त्रीत्वं तदा एव वक्तुं शक्यते इति कृत्वा अकृते एव समासे समासात् प्रागेव अलौकिके विग्रहवाक्ये मया उत्तरपदस्य अवयवीभूय समासान्तप्रत्ययः क्रियते इदानीं बहुगोमत् का इति बहुजस् गोमत् जस् इत्यत्र कप्रत्ययः क्रियते कप्रत्यये कृते बहुगोमत् का इति भविष्यति इदानीम् अन्यपदार्थः स्त्रीलिङ्गः इति कृत्वा किम् आयाति अत्र स्त्रीलिङ्गप्रत्ययः कर्तव्यः परन्तु उगितश्च इति ङी प्रत्ययः इदानीं न भवति कुतः उगित् यद्यपि बहु गोमत् इति उगित् भवति चेदपि गोमत्का इति शब्दः ककारात् का इति अन्तः अस्ति तद् उगिदन्तो नास्ति इति कृत्वा अकारान्तत्वात् किं भविष्यति तावेव भविष्यति प्रत्ययस्थात् इत्यादिना तत्र बहुगोमत्का प्रत्ययस्थात् नास्ति बहुगोमत्का इत्येव इष्टं रूपं सिद्ध्यति वक्तुः कोऽभिप्रायः अत्र उक्त नियमस्य विषये एव नास्ति कुतः उक्तः नियमः कदा प्रवर्तते स्त्री प्रत्ययः एवं तद्धितप्रत्ययश्च युगपत् यत्र प्राप्तौ तत्र किं कर्तव्यम् इति सन्देहे नियमेन किं क्रियते पूर्वं स्त्री प्रत्ययः अनन्तरं तद्धितप्रत्ययः इति व्यवस्था कृता इदानीं मनोरमाकारेण कीदृशं समाधानम् उक्तं ओह यस्याम् अवस्थायां स्त्री प्रत्ययस्य प्रसङ्गे एव नास्ति तस्यामेव अवस्थायां मया समासान्तः कप्रत्ययः क्रियते इदानीम् अनन्तरं समासे कृते समासे इदानीं स्त्रीत्वस्य विवक्षा अस्ति इति कृत्वा अत्र द्वयोः युगपत् प्रसङ्गो नास्ति इति कृत्वा इदानीम् अन्तरङ्गबहिरङ्गभावोऽपि नास्ति इति कृत्वा अत्र बहुगोमत्का इत्यत्र उक्तन्यायस्य सञ्चार एव नास्ति विरोधोऽपि नास्ति इति समाधानम् अवोचत् अयं विषयः गृहीतं वा इदानीं तत् प्रतिपादनावसरे किं वक्तव्यं तेन उत्तर समाधानं किम् उक्तन्य विषय प्रकृत संदर्भः कः उक्त एवं सति तर्हि एतादृशयोः प्रक्रिया तत्र बहुगोमती का कुत्र यदा इदानीम् उक्तं पूर्वं समासान्तः प्रत्ययः क्रियते तदनन्तरं ङी प्रत्ययः क्रियते तर्हि एकस्मिन् पक्षे बहुगोमता इति सिद्धं तर्हि बहुगोमती का तत्तु यः मया उक्तं खलु बहुगोमतीकः इति शब्दः न भवति इति भवता वक्तुं न शक्यते मया गोमत् शब्द एव प्रथमं निष्पादितः स्त्री तस्मात् उगितश्च इति ङी प्रत्ययः कृतः अत्र अयमेव न्यायः गोमती शब्दात् केवलं गोमत् शब्दः तस्मात् स्त्रीत्वविवक्षायां गोमती उगितश्च इति ङी प्रत्ययो जातः गोमती शब्दे जाते तदनन्तरं बहुशब्देन समासः क्रियते चेत् इदानीमपि युगपत् प्रवृत्तिर्नास्ति पूर्वमेव स्त्री प्रत्ययो जातः तादृश स्त्री प्रत्ययान्तस्य बहुशब्देन समासः क्रियते चेत् बहुगोमती तस्मात् कप्रत्ययः बहुगोमतीकः नास्ति तत्र क्लेशः एव नास्ति कुत्र समस्या अस्ति वर्तिपदार्थः पुंलिङ्गः अन्यपदार्थश्च स्त्रीपदार्थः तदा एव इदानीं बहुगोमत्कः तत्र तु अस्माकं बहुगोमत्का स्त्रीलिङ्गे बहुगोमत्का इति रूपम् अपेक्षते तत् कथं सिद्ध्यति इत्यत्र प्रकृते विचारः कृतः किं भट्टजी प्रष्टव्यं भवतु इदानीं तत्र अनेन एतावदेव समाधानं वक्तव्यमस्ति किं भवद्भिः यः नियमः उक्तः तस्य नियमः यः उक्तः नियमस्य विषयता अत्र नास्ति इत्येव खलु तथा नियमः एव नियमो नाम कः अनियमे परिभाषा इत्येव अर्थः अनियमे नियमकारिणी यत्र अनियमो वर्तते अनियमो नाम सन्देहः यत्र सन्देहः वर्तते किं कर्तव्यमिति अस्माकं नियमो न जातः निश्चयो न जातः तदा एव एतादृश नियमेन किञ्चित् कर्तुं शक्यते इदानीं मम सन्देहः एव नास्ति कुतः अकृते एव समासे
मया अलौकिकप्रक्रियावाक्ये एव समासान्तप्रत्ययः क्रियते इति कृत्वा तस्याम् अवस्थायां स्त्रीत्वभानमेव नास्ति। अतः कप्रत्यये एव पूर्वं कर्तव्यः। अत्र कप् पश्यतु, अनेन अनया का स्थितिर्जाता, ज्ञापकस्य यत् फलं तदेव फलं खलु साधितं। ज्ञापकेन भवता किं साधितं? यत् अन्तरङ्गत्वात् इदं कर्तव्यम् इति जातं पर्याप्तम् इत्यर्थः। अयमेव अंशः मुख्यः। यत्र युगपत् प्राप्त विरोधार्थं तु सन्देहः अपेक्षते। इदानीं पूर्वस्यामेव अवस्थायां यथा स्त्रीत्वभानं नास्ति, स्त्रीत्वभानात् प्रागेव मया कप्रत्ययः क्रियते, तदनन्तरं स्त्रीत्वभानमस्ति इति कृत्वा अत्र उक्तन्यायस्य सञ्चारो नास्ति इति समाधानम् उक्तम्। एतावदेव वक्तव्यम्। एतावत्येव वक्तव्ये तेन किं कृतम्? अलौकिकप्रक्रियावाक्ये इति समीचीनं। तद् गोस्त्रियोरुपसर्जनस्य इति भाष्ये एव भाष्यकारैः तादर्थ्यात् ताच्छव्यम् इत्यनेन समासान्ताः इति सूत्रे समासशब्देन समासाय यद्वाक्यं तद्वा अलौकिकविग्रहवाक्यं स्वीकर्तव्यमिति भाष्यकारेणेव उक्तम्। तथा वक्तव्ये उत्तमपदस्य अवयवी भूय समासान्तः प्रवर्तते इति लक्ष्यमाणत्वात् इत्युक्तं। तत्र शब्दरत्नकाराणां अनुपपत्तिरस्ति। का अनुपपत्तिः इत्युक्तौ यद्यपि भाष्यपर्यालोचनया अर्थद्वयं भाति, परन्तु यदा मद्वद् 18 वारं भाष्यं पठ्यते चेत् तत्र भाष्यस्य आशयः अवगम्यते। भवद्भिः भाष्यस्य आशयः न गृहीतः, अहं भाष्यस्य आशयं विवृणोमि इत्यभिप्रायेण प्रवर्तते। इदानीम् अयं मया आरम्भदिने एव उक्तं। कश्चित् ग्रन्थकर्ता अन्यं खण्डयति इत्युक्तौ अस्य अत्यन्तं वैदुष्यमस्ति, तस्य वैदुष्यं नास्ति इति नार्थः। अस्यापि खण्डयिता अग्रे आगमिष्यति इति बुद्धेः खलु। यदा बुद्ध्या यदा आलोच्यते तदपेक्षया बुद्धिमान् भवितुमर्हति। अतः किञ्च मनोरमाकार्यस्य इदानीं काशिकां बहवः खण्डयन्ति, परन्तु काशिकाकारकाले इयं स्थितिरासीत्। तैः सूत्रार्थः भाष्याद् आनेयः। अस्माभिः विवरणवृत्तिवाक्यं यत् पठ्यते ततः पूर्वं वृत्तिवाक्यं नासीत्। तर्हि भाष्यवार्तिकादिग्रन्थैः तादृश सिद्धान्तभूतमर्थम् आनीय तैः व्यवस्था कर्तव्या। तत्र व्यग्रता तस्मै कुतः तादृश सिद्धान्तकथने ते व्यग्राः इति कृत्वा मध्ये मध्ये काचित् त्रुटिर्भवति। तर्हि ततः अनन्तरं ये आगताः इदानीं भाष्यात् अयमर्थः विलोडनीयो नास्ति, पूर्वमेव तैः कार्यं कृतमस्ति, ततः उपरि एव आलोचनीयम्। उपरि एव यः आलोचयति अत्र दोषान् पश्यत्येव। अवगतं वा? यत् साक्षात् तेषां पुरतः कः ग्रन्थः आसीत्? भाष्यग्रन्थे एव आसीत्। यदा तृतीयस्तरे ग्रन्थद्वयमस्ति, अतः अस्य अर्थः कः इति आलोचयितुं द्वितीयग्रन्थमपि पश्यति। चतुर्थः यः आगच्छति तस्य निकटे ग्रन्थत्रयमस्ति इति कृत्वा अस्य अधिगमस्तरः वर्धितो जातः। सुलभम् अवगन्तुं तेन अर्थं कार्यं तेन कृत्वा स्थापितं, केवलम् अवगन्तव्यं। भाष्यात् तस्य सारः निष्कृष्य स्थापितः। अतः यः खण्डयति तस्य समयः अधिकः अस्ति, नाम अत्र इतोपि विषयं परिशीलयति। अत एव अस्माकं गुरुपरम्परायां गुरुखण्डनेपि दोषो नास्ति। अहम् एकं श्लोकं वदामि। सामान्यतः गुरोः खण्डनं न कर्तव्यं खलु, गुरो भक्तिर्भवेत् खलु, परन्तु येषां ग्रन्थान् वयं पठामः ते सर्वे अस्माकं गुरवः एव। भट्टोजीदीक्षितः अस्माकं गुरुर्नास्ति वा? यदि सः गुरुर्नास्ति तदीयग्रन्थं वयं किमर्थं पठामः? अतः नागेशः अस्माकं गुरुर्नास्ति वा? किञ्च नागेशस्य भट्टोजीदीक्षितः गुरुर्न भवति वा? तदीयग्रन्थमेव खलु पठितवान्। सः गुरुखण्डनं तत्र एकं श्लोकं समीचीनम्। अहम् एकनिमिषम्। यद्यप्यत्र गुरोः कृतावपि ममाप्युद्भाव्यते काचन असम्भूतिः तदपि प्रचारप्रचुरे नैषा पुरोभागिता। किन्तु क्ष्मातिलकाः कुशाग्रधिषणाः सिद्धान्तबद्धादराः मद्वाक्यं परिहृत्य तत्कृतिमिमम् अलङ्कुर्वन् प्रियं मे मतिः इति। गुरोः कृतौ यद्य गुरुः कश्चन योग्यः, भट्टोजीदीक्षितापेक्षया कः योग्यः अस्ति? सिद्ध इदम् उच्यते खलु,
ट्रेंड फॉलोअर न सन्ति, ट्रेंड सेटर्स अस्ति, ट्रेंड सेटर अस्ति सः। एतावत्पर्यन्तं कौमुदी काशिका परम्परा एव आसीत्, तां परम्परां एकेन यत्नेन भञ्जयित्वा स्वकीयग्रन्थ एव पठनीयः इति यः प्रभावम् आभारतम् एक भारतस्य एकस्मिन् कोणे न, सः महान् विजयो नास्ति। वत्सर तत्र शतत्रयं जातं खलु, 300 वत्सराणि अतीतानि, परन्तु कौमुद्याः प्रभावः इञ्चपि न्यूनं न जातम्, एकमपि अंशः न्यूनो न जातः इति कृत्वा तस्मिन् ग्रन्थे कियान् प्रभावो भवेत्। अवश्यं सः अत्यन्तम् उत्कृष्टो ग्रन्थः, परन्तु सः स्वगुरुं खण्डयति, तमपि अन्ये खण्डयन्ति इत्युक्तौ सः बुद्धिहीनः इति न, सः बुद्धिहीनः न। कुतः? यद्यत् यत्र मम यद्यप्यत्र गुरोः कृतावपि मम, कुतः अहमपि ममापि बुद्धिः कार्यं करोति भोः। यदा यः पठति तस्य अवश्यं बुद्धिः कार्यं करोति। तत्र चेत् उक्तायां युक्तौ रुचिर्नास्ति चेत् असम्भूतिः उद्भावयितुं शक्यते। इदानीं भवन्तः पठन्ति, परन्तु उद्भावनार्थं या अरुचिः असम्भूतिः नाम यद् अस्वारस्यं भवद्भिः प्रतिपाद्यते तत्र हेतुः दृढो भवेत्, अज्ञानं तत्र न भवेत्। असम्भूतिः प्रश्नः द्विधो, अस्वारस्यं द्विधा भवति, नावगम्यते चेदपि प्रश्नो भवति, सम्यक् अवगम्यते चेदपि समीचीनम् इति न भवति खलु। अस्माकं भारतदेशे तादृशाः विद्वांसाः आसन्। महाराजः इति केरलेषु महाराजसंस्थानम् इति आसीत्। इदानीं यथा सर्वेषु शृङ्गगिरौ वाक्यार्थः इति अत्यन्तं प्रसिद्धः खलु, तद्वत् ततः पूर्वं वत्सरत्रयात् 300-400 वत्सरात् प्राक् महाराजसंस्थाने वाक्यार्थो नाम सर्वस्य अवकाशो नास्ति, अत्यन्तं प्रसिद्धानामेव तत्र प्रवेशः इति। तत्र वाक्यार्थे अवसरो लब्धश्चेत् सः विद्वान् इति। तेषां कीदृशी विद्वत्ता इत्युक्तौ, इदानीं ते मुक्तावल्याः सुबोधिनी इति एकं व्याख्यानमस्ति, तस्याः व्याख्यानकर्तारः महाराजः। स्वयं महाराजा न्यायशास्त्रज्ञः, अत्यन्तं निपुणः विद्वान् अस्ति। यादृशमपि लक्षणं वदन्तु, तेषां गुरूणां विषये ते एवं वदन्ति। सिद्धान्तः उक्तः, कश्चन सिद्धान्तः परिष्कारः उक्तः, परिष्कारे अर्थे उक्ते ते इतः परं पृच्छन्ति, सर्वोऽपि दोषः परिहृतः खलु, इदानीं छात्रस्य श्रोतुः आप्शन् दास्यन्ति, तव अस्मिन् लक्षणे अतिव्याप्तिरपेक्षते वा अव्याप्तिरपेक्षते वा इति पृच्छन्ति। किम् इदानीं पङ्क्तिं पठामि, इयं पङ्क्तिः समीचीनं समन्वय, अस्याः पङ्क्तेः समीचीनसमन्वयः अपेक्षते वा दुष्टः समन्वयः अपेक्षते वा, उभयं कर्तुं समर्थः, तेषां सामर्थ्यं तत्। यं कमपि विषयं ददतु, ते किं वदन्ति, अत्र भवतां अव्याप्तिः अपेक्षते वा अतिव्याप्तिः अपेक्षते वा, इदं समर्थनीयं वा। त्रिधा, इदं समर्थनीयं चेदपि समर्थयामि, इदं दुष्टं यत्किमपि, एकं योग्यम् एकम् अयोग्यम् इति नास्ति। तादृशी विद्वत् परम्परा, तादृशाः अत्र वयं तादृशपरम्परायां वयं स्मः। अतः तादृशी विद्वत्ता भवति न भवति इति अन्या कथा, परन्तु एतादृशपरम्परासु एते अवश्यम् आगच्छन्ति। भट्टोजीदीक्षितः तादृश एव, अत एव अस्माकं पुरतः यः व्यक्तिरस्ति स एव तादृशश्चेत् इदानीम् अस्य ग्रन्थस्य प्रभावं वयं जानीमः खलु, अवश्यम् अस्य विद्वत्ता तादृशी एव भवेत्। दोषः कथनीयश्चेत् दोषः, अत एव अहं वारं वारं वदामि, नागे शब्दरत्नकारः मनोरमाकारं खण्डयति इत्यस्य कः अर्थः? मनोरमायां न्यूनता नास्ति, यद्यपि मनोरमाकारः अनन्तरं भविष्यति तर्हि शब्दरत्नं खण्डयत्येव। तदा बुद्धिः तथा अस्ति, बुद्धिः कार्यं करोति, अतः बुद्धिः अत्र प्रबला वर्तते इति कृत्वा व्यक्तेः उपरि तदेव इदमेव अत्यन्तं मुख्यं। गुरोः कृतावपि ममाप्युद्भाव्यते काचन असम्भूतिः, तदपि कुतः प्रच भो अहं तदीयं वक्तुं तेन यदुक्तम्। इदानीम् अस्माभिः कौमुदी व्याकरणशास्त्रं पठ्यते, व्याकरणशास्त्रे अस्माकं दायित्वं किमस्ति? अन्यः किञ्चित् वदति तदेव पुनः रटामः, किं तेन वयं किं चिन्तयामः, अहं वैयाकरणः इति। अत्र मया किं कृतम्? अन्येन शोधनं कृतं, PhD थीसिस् अन्यस् अस्ति भोः, इदं थीसिस् अस्ति। मनोरमा कौमुदी इति एकं थीसिस् अस्ति। कथम् अहं कौमुदी थीसिस् इति निरूपयामि। कथं? भवन्तः भ्वादिप्रकरणं पठन्तु, अहं पाठकाले अनुभूतवान्। दशकन्याम्
सर्वेषां धातूनां रूपाणि न वदति, परन्तु तादृशं रूपं वदति यत्र अस्माकं भ्रमो भवति। अहं प्रथमं किं करोमि, पुस्तकम् अदृष्ट्वा धातुरूपं पठामि। यत्र धातुरूपं तेन केवलं भूते लुङ् रूपः दीयते, भूते लुङ् रूपं दीयते, कदाचित् लीट् रूपं दीयते, तद् अनालोच्य क्रियते चेत् के पूर्वधातुसंस्कारेण पठ्यते चेत् तद् अशुद्धरूपमेव आयाति। सः ग्रन्थकर्ता तथा आलोचयति, पठनकाले पठिता अत्र दोषं करोति, अत्र दोषं करोति, अत्र अस्य मतिभ्रमो भवति इत्यरीत्या तन्मात्ररूपं तत्र निर्दिशति। अतः सः लेखनकाले एव यः पठति सः कथम् आलोचयति इति आलोचयति। संस्कृतक्षेत्रे रिसर्च् एतादृशमेव भवेत्। अस्ति अस्माकं पुरतः एतावत् ग्रन्थराशिरस्ति, तत्र नूतनम् अस्माभिः किं कर्तव्यं, किमपि न क्रियते। थीसिस् नाम तादृशं भवेत्, परन्तु तादृशं तु अद्यत्वे विरलं जातम्। अस्मात् ग्रन्थात् इदमेव अवगन्तव्यं, संस्कृतक्षेत्रे कुत्र तेन कथं व्यवहारः क्रियते तद्दृष्ट्वा कदाचित् मम अश्रुरेव आगतं, एवम् आलोचयति खलु। यत्र किमर्थं मध्ये मध्ये रूपं वक्तव्यं तद् ज्ञायते एव खलु। तत् पुस्तकं पिधाय पठन्तु, तस्मिन् लक्ष्ये भवति अभवत् एवं खलु, भवति बभूव इति क्रमेण भविता भविष्यति भवतु अभवत् इत्यादि रूपेण पठ्यन्ते। अस्माभिः पठनकाले प्रतिधातुः दशानां लकाराणाम् आदिमं रूपं वक्तव्यम् इति नियमः। यदा एवम् आदिमलकारस्य रूपम् उच्यते, भवति बभूव भविता भविष्यति, यत्र अस्माकं त्रुटिर्भवति तत् तादृशमेव रूपं तत्र लिखति। इदं रिसर्च् अस्ति। अवश्यं भवन्तः अपि तत् दशगणी पठनावसरे आलोचयन्तु। तत् पूर्वं धातुमात्रं पश्यन्तु, तत्र यद् रूपं लिखति सूत्रस्य विशेषः अस्ति चेत् पर्याप्तम्। इदं यत्र सूत्रं नास्ति तत्रापि मध्ये मध्ये रूपं लिखति। वक्तु अग्रे यः पठति तर्हि नाम अग्रे स्वग्रन्थरचनोत्तरं यत्र यत्र वक्तॄणां भ्रमो भवति इति पूर्वमेव सः जानाति। इदं तस्य सामर्थ्यम्। इदं सर्वं मया किमर्थमुच्यते, एकस्य मनोरमाकारस्य उपरि खण्डनेन तस्य ज्ञाने न्यूनता अस्ति इति न, बहु परिश्रमः। सः अत्यन्तं निपुणः, परन्तु तस्य बुद्धिः अन्यत्र कार्यं कृतवती। अत्र विषये अत्र शब्दरत्नकारः यथा बुद्धिमान् तथा शब्दरत्नकारोऽपि तथैव प्रबलः इति कृत्वा अत्र अस्वारस्यं प्रदर्शयति। पुनश्चेत् भट्टोजीदीक्षितः आगच्छति, अत्र किं समाधानं वक्तव्यम् इति स एव पश्यति। पुरस्तात् इदानीम् एवम् उक्त्वा तत् प्रतिपादनावसरे अत्र सः विरोधः आगतः। तद्विरोधपरिजिहीर्षया किं कृतं, भो अत्र सः न्यायः न प्रवर्तते, अलौकिके विग्रहवाक्ये एव समासान्तः भवति, अनन्तरं ङी प्रत्ययः कर्तव्यः। एतावदुक्त्वा विरमणं कर्तव्यमासीत्, न विरमणं कृतम्। उत्तरपदस्य अवयवीभूया इति प्रवृत्तं। तत् किमर्थम् उक्तम् इत्युक्तौ तेषां तत्र अभिप्रायविशेषः वर्तते। दीक्षिताः किं चिन्तयन्ति, सूत्रे समासान्ताः इति सूत्रं वर्तते। समासान्ताः इति यदि उत्तरपदस्य अयम् अवयवो न भवति, विशिष्टस्यैव अवयवो भवति, तर्हि समासात् इत्येव पर्याप्तं। विशिष्टं तु समासः, यथा समासात् परो भवति इत्यर्थः। अतः समासात् इत्युच्यते चेदपि समासात् परो भवति, समासात् यः परो भवति समासस्यैव अवयवो भवति इति वक्तुं शक्यते। तथापि सूत्रकारः समासान्ताः वर्णेनाप्यनर्थकेन न भवितव्यम्। समासाद् इति वक्तव्ये समासान्ताः इति निर्दिशति इति कृत्वा अन्तशब्दस्य किञ्चित् कार्यं कर्तव्यं। किं तत्, सः उत्तरपदस्य अवयवः इति तस्य प्रयोजनं चिन्तयति। उत्तरपदस्य अवयवत्वे एकं प्रयोजनम् अग्रे स्त्रीलिङ्ग समासान्तः इति सूत्रप्रयोजनावसरे किं स्त्रीलिङ्गसिद्धिः अतिधीवरी इत्यत्र स्त्रीलिङ्गप्रयोगः अपेक्षते। अतिधीवरी इत्यत्र विगोः इति सूत्रेण ङीप् अपेक्षते, तदर्थम् उत्तरपदस्य अवयवः इति वक्तव्यम् इति। मनोरमापुस्तकमस्ति वा? सम्पूर्णमनोरमापुस्तकं हिन्दी भैरवी भावप्रकाशसहिता। इदं ददातु। अविभावः अस्ति वा? अविभावः अस्ति।
अस्मिन् ग्रन्थे अन्तिमो विचारः भवताम् इदानीं विचारो नास्ति भवतां समासान्तः इति समासस्य समासार्थ उत्तरपदस्य च उत्तरपदस्य वा चरमावयवः इत्यर्थः तेन उपशरदम् इत्यत्र नाभीभावादित्यं द्विपुरी इत्यादौ द्विगोः इति नीश्च सिद्ध्यति इति मनोरमायाम् उक्तम् द्विपुरी इति तत्र पश्यन्तु तेषां कः अभिप्रायः उभयमपेक्षते इति तैः समासार्थोत्तरपदस्य वा चरमा समासार्थं यद् वाक्यम् अलौकिकविग्रहवाक्यं तत्र यद् उत्तरपदं तत्र अवयवीभूया इत्यपि व्याख्येयं मम अयं निर्बन्धो नास्ति मनोरमाकारस्य उत्तरपदस्यैव अवयवो भवति इति नास्ति समासस्यापि अवयवो भवति समासस्य कुतः उपशरदम् इति एकः शब्दः तत्र नाव्ययीभावादोत्वपञ्चम्याः इति अमादेशः कर्तव्यः तत् कथं सिद्ध्यति तत् कदा सिद्ध्यति इत्युक्तौ अव्ययीभावः कुत्र अस्ति विशिष्टे अस्ति अव्ययीभावस्तु उत्तरपदमात्रे नास्ति अव्ययीभावः अकारान्तः अपेक्षते अव्ययीभावो नाम समासः अतः इदं विशिष्टात् भवति इति कृत्वा कदाचित् उपशरदं तत्र उपशरदं अम्प्रत्ययः उपशरदम् इत्यत्र शरच्छब्दस्य अयम् अवयवो न उपशरच्छब्दस्य अयम् अवयवः इति कल्पनीयम् अन्यथा उपशरदम् नाव्ययीभावादोत्वपञ्चम्याः इति विशिष्टादेव इति स्वीकर्तव्यम् अन्यथा शरदम् इति शरच्छब्दस्य अयम् अवयवो भवति चेत् शरच्छब्दः अकारान्तः स्यात् तर्हि तत्र नाभीभावः तत्र उपशरदम् इत्यत्र अवीभावसमासः कर्तव्यः शरत्प्रभृतीनि च वा अवीभावे शरत्प्रभृतिभ्यः इत्यनेन समासः तत्र शरच्छब्देनैव समासः उक्तः अवगतं खलु बहु समीचीनं तेन टच् प्रत्ययः उक्तः टच् प्रत्यये अयं यः टच् उपशरदम् इति उपशरद तस्मात् अं प्रत्ययः इदानीं पश्यन्तु सम्यक् उक्तं टच् प्रत्ययः नाव्ययीभावादोत्वपञ्चम्याः इति कदा भवति अकारान्तश्चेत् शरच्छब्दः अकारान्तो वा अकारान्तो नास्ति कः अकारान्त यदि उत्तरपदस्य अवयवो भवति चेत् शरच्छब्दः इदानीं तत्र समासान्तः टच् प्रत्ययः कृतः टच् वा अच् वा टच् एव टच् प्रत्ययः कृतः यदि टच् समासान्तप्रत्ययश्चेत् उत्तरपदस्य अवयवो भवति तर्हि उत्तरपदं शरदा इति अकारान्तं जातम् अवीभावस्तु तन्मात्रे नास्ति मम तु किमपेक्षते यः अवीभावः सः अकारान्तः अपेक्षते तदा एव नावीभावादोत्वपञ्चम्याः इति अमादेशः आयाति तदा उपशरदम् इति रूपं सिद्ध्यति उत्तरपदस्यैव अवयवः इत्युच्यते चेत् इदानीम् उत्तरपदम् अकारान्तं परन्तु समासः कः उपशरद् इति समासस्तु कः उपशरद् स तु अकारान्तो नास्ति इति कृत्वा अवीभावस्तु शरच्छब्देन खलु अवीभावसमासः तदनन्तरं टच् प्रत्ययश्चेत् अतः समासस्यैव अयम् अवयवः इति वक्तव्यम् इति तद् इदं दीक्षितस्य सम्मतम् असम्मतं नास्ति उभय दीक्षितः किं वदति उभयं स्वीकर्तव्यम् इति वदति उपशरदम् इत्येतदर्थं तत् स्वीकर्तव्यम् द्विपुरी इति एकं द्वितीयं प्रयोजनं द्विपुरी इत्यत्र द्विगोः इति सूत्रेण तत्र ङी प्रत्ययः कर्तव्यः अस्ति स्त्रीलिङ्गः द्विगोः इति ज्ञीषश्च सिद्ध्यति इति तत्र यदि तत्र अत्रापि अच् प्रत्ययो भवति तद् प्रथमसूत्रमेव अस्ति तत्
अहमेव वदामि। ऋक्पूरब्धुः पथामानक्षे इत्यनेन समास ऋक्पूरब्धुः पथामानक्षे इत्यनेन अच् प्रत्ययो भवति। अत्र अकारान्तोत्तरपदो द्विगुः स्त्रिया द्विगोः इति सूत्रेण कदा ज्ञीप् भवति? द्विगोः इति ज्ञीप् स्त्रीलिङ्गे विद्यमानस्य अकार द्विगुसमासस्य ज्ञीष् प्रत्ययः इति तस्य सूत्रस्य अर्थः। स्त्रीलिङ्गे विद्यमानः यः द्विगुसमासः तस्य ज्ञीष् प्रत्ययः इत्यर्थः। परन्तु अयं विपुरा इति शब्दः इदानीं ऋक्पूरब्धुः पथामानक्षे इति समासान्ते अच् प्रत्यये कृते विपुरशब्दः स्त्रीलिङ्गे वर्तते इति कथं ज्ञायते इत्युक्तौ तदर्थम् एकं वार्तिकम् उक्तम्। अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति एकं वार्तिकम्। उत्तरपदम् अकारान्तं भवति चेत् तत्र अकारान्तेन सह द्विगुसमासो भवति चेत् सः स्त्रीलिङ्गे भवति इति नियमः। इदानीं समासस्यैव अवयवश्चेत् उत्तरपदं तु अकारान्तं नास्ति, समासे एव अकारान्तः। सः द्विपुरा इत्यत्र द्विपुरी इति ज्ञीप् सिद्ध्यर्थम् अकार तत्र द्विगोः इति सूत्रेण ज्ञीष् कदा भवति? स्त्रीलिङ्गे विद्यमानस्यैव शब्दस्य भवति। स्त्रीलिङ्गत्वं पूर्वमेव निश्चयं। सर्वे अत्र भ्रमः कः? स्त्रीप्रत्ययेन स्त्रीत्वं न द्योत्यते। स्त्रियामित्यनेनैव स्त्रियामित्यस्य द्योतकत्वं व्यवस्थापितं। पूर्वमेव अयं स्त्रीलिङ्गशब्दः इति ज्ञातव्यः निश्चयः, तत्र ज्ञीष् भवति इत्यर्थः। स्त्रियां विद्यमानस्य द्विगुशब्दस्य ज्ञीष् भवति इति। परन्तु स्त्रियां वर्तमानत्वं कथं ज्ञायते? उत्तरपदम् अकारान्तं भवति चेत्। उत्तरपदम् अकारान्तं कदा भवति? अयम् उत्तरपदस्य अवयवो भवति चेत्। अतः लक्ष्यानुसारेण अर्थद्वयं स्वीकर्तव्यं। द्विपुरी इत्यत्र द्विगोः इति ज्ञीषसिद्ध्यर्थम् एव लक्ष्यं तु अस्माकं मुख्यं व्याकरणशास्त्रे लक्ष्यानुसारेण खलु सूत्राणां व्याख्यानं कर्तव्यं। द्विपुरी इत्यत्र ज्ञीषसिद्ध्यर्थम् अस्माभिः किं कर्तव्यम्? उत्तरपदस्यापि अयम् अवयवो भवति इति कल्पनीयम् इत्यभिप्रायेण प्रकृतसूत्रे किम् अवोचत्? उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति तेन उक्तम्। अस्य मनोरमाकारस्य अयमभिप्रायः इति केचन वर्णयन्ति। उत्तरपदस्यैव केवल अर्थः अस्तु। उत्तरपदस्य अवयवश्चेत् समुदायस्यापि अवयवावयवः समुदायावयवः इति न्यायः। अवयवावयवः समुदायस्यापि अवयवो भवति इति तन्यायं स्वीकृत्य उत्तरपदस्य अवयवत्वम् उच्यते चेत् समासस्यापि अवयव, परन्तु तन्नेष्ट तत् क्लिष्टमस्ति इति। क्वचित् अस्ति क्वचित् नास्ति। इदानीं हस्ते अङ्गुलेः उपरि ताडनं जातं चेत् व्रणादिकं जातं चेत् अङ्गुलिः हस्तस्य अवयवः, हस्तं तु शरीरस्य अवयवः। इदं शरीरे वेदना वा न वा? अङ्गुलिवेदनापि शरीरवेदना इति गण्यते। इति कृत्वा अवयवावयवः समुदायस्याप्यवयवः इत्यपि प्रतीतिरस्ति, परन्तु क्वचित् व्यभिचारोऽपि अस्ति। अवयव अतः अयं न्यायः स्वीकर्तव्यो वा न वा, तेन न्यायेन योजनीयं वा न वा इति गूढार्थदीपिका इति एकं व्याख्यानमस्ति परिभाषेन्द्रशेखरस्य। तस्मिन् व्याख्याने बहु विस्तृतः कृतः, परन्तु अस्माकं विषयान्तरे गमनं मास्तु। प्रकृते मनोरमाकारेण उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति वक्तुं तेषां विपुरी इति एकं लक्ष्यम् अस्ति इति। मनोरमा इदानीं शब्दरत्नकारः तम् अंशं खण्डयति। अत्र उभयम् उत्तरपदस्य समासस्यापि अवयवः उत्तरपदस्यापि अवयवः इति अंशद्वयं न वक्तव्यं। तर्हि द्विपुरी इति कथं सिद्ध्यति इति लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गस्य इति नियमः। शास्त्रं लिङ्गानुशासनार्थं न प्रवृत्तम्। यद्यपि लिङ्गानुशासनं वर्तते, लिङ्गानुशासनेपि विधिर्नास्ति। लिङ्गम् अशिष्यं लिङ्गं कथं भवति इति व्याकरणस्य यत्र सम्भवति तत्र वदामः, परन्तु लिङ्गार्थं लिङ्गं न सिद्ध्यति इत्यभिप्रायेण अस्माभिः एतादृशी कल्पना नापेक्षते। यथा अत्र कुतः द्विगुसमासस्थले त्रयाणां भुवनानां समाहारः त्रिभुवनं, द्वयोः पुर्योः समाहारः द्विपुरी इति तत्र भुवनशब्दः अकारान्तः अस्ति। अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः तत्र किमर्थं स्त्रीलिङ्गप्रत्ययो न जातः? भवन्तः वदन्ति अकारान्तोत्तरपदो द्विगुः, अस्य युक्तिः अत्यन्तं प्रबला वर्तते। भवन्तः द्विपुरी इति रूपसिद्ध्यर्थं द्वयोः पुर्योः समाहारः इत्येव समाहारः, अत्र स्त्री विशिष्टात् स्त्रीत्वभानं किमपि नास्ति। अत एव अकारान्तोत्तरपदुः खट्वा शब्दः वर्तते। खट्वा बेड्, तत्र स्त्रीत्वमस्ति वा? परन्तु स्त्रीलिङ्गशब्दः
तद्वत् विपुरी शब्दोऽपि स्त्रीलिङ्गशब्दः तदर्थम् अकारान्तोत्तरपदुः त्रिभुवनशब्दे त्रयाणां भुवनानां समाहारः त्रिभुवनं तत्र तु त्रिभुवनी इति रूपं न जातम् वार्तिकमस्ति चेदपि किम् अकारान्तोत्तरपदो द्विगुस्त्रियाम् इष्टः इति वार्तिकसत्त्वेपि त्रिभुवनम् इत्यत्र लिङ्गं न जातं विपुरी इत्यत्र तु भवति कः निर्बन्धः अतः वार्तिकसत्त्वेपि त्रिभुवनम् इत्यत्र लिङ्गं न जातम् एकत्र स्त्रीप्रत्यय स्त्रीलिङ्गं न जातम् इत्यत्र का व्यवस्था कर्तव्या लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गस्य इत्येव स्वीकर्तव्यं तेनैव गते द्विपुरी इति रूपसिद्ध्यर्थं भवता किमर्थं प्रयासः क्रियते तदपि लोके त्यज्यताम् यथा लोके व्यवहारः अस्ति तथा प्रयुक्त अस्माकं तु ब्रह्मास्त्रमस्ति एव किं तद् प्रयुक्तानामिदमन्वाख्यानम् अत्यधिकं क्लेशः आगच्छति चेत् अनभिधानं ब्रूमः अधिकं चेत् एवमेव प्रयोगः इति ब्रूमः इदं मया परिहासार्थमुच्यते नासूया कर्तव्या यत्र अनुगमः क्रियते सूत्रशास्त्रं तदा एव शास्त्रस्य तदा एव शास्त्रत्वं यत् व्यवस्था कर्तव्या यत्र सुतरां व्यवस्था न सम्भवति तथा यथा लोकं स्वीकुर्मः इत्यर्थः अवगतं वा का समस्या अस्ति भवत्याः किञ्चित् समस्या भाति किं वदतु पृच्छतु फोन् मैक् स्वीकरोतु गोः इत्यत्र सूत्रे सिद्धान्तकौमुद्यां त्रिफला इत्यादिषु फलशब्दस्य अजादितष्टाप् इत्यत्र अजादिगणे पाठात् इति उक्तं तथा अत्र किमपि व्यवस्था कापि व्यवस्था वर्तते वा व्यवस्था कर्तव्या सम्यक् एव समीचीनं पृष्टं तथापि अकारान्तोत्तरपदो द्विगुः स्त्रियाम् इष्टः इति त्यक्तं वा न वा द्विगुः इति सूत्रस्य बाधः कृतो वा न वा नाम अन्या व्यवस्था अपेक्षते इति जातं वा न वा चेत् जातं चेत् किमर्थम् अत्रापि तथैव कुर्वन्तु द्विगुः अत्र पाठो न येषां भवताम् अपेक्षा अस्ति तत्र यत्र स्त्रीत्वस्य अपेक्षा अस्ति तत् तेषां पाठे कुर्वन्तु अन्यथा ज्ञीष् गण गौरादिगणं वर्तते तत्र पाठयन्तु तदर्थम् अकारान्तोत्तरपदो द्विगुः तदर्थम् उत्तरपदस्य अवयवः इत्यादिकं किमर्थं कल्पनीयं गणपाठः इति एकमस्ति एव किञ्च गणपाठः क्लिष्टः खलु तदपि इदानीं लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गस्य इत्यस्य गणे पाठः इत्यस्य भेदं वदतु गणपाठः इत्यस्य कः अर्थः अत्र सूत्रकारेणापि सूत्रैः व्यवस्था कर्तुं न शक्यते इति कृत्वा खलु एकः गणः कृतः अस्मिन् गणे पठितानां शब्दानाम् इयमेव कथा इति वदति खलु भवतु परन्तु सा व्यवस्था तदस्माकम् इष्टापति इदानीं गौर्यादिगणमपि अस्ति नीष् तत्र अस्य पाठं येषां नीष् अपेक्षते तेषां पाठम् अत्र कल्पयतु येषां नीष् नापेक्षते लिङ्गमशिष्यत्वं लिङ्ग अकारान्तोत्तरपदो द्विगुः स्त्रियाम् इष्टः इत्यनेन किं साधितं तदस्ति चेत् अकारान्तोत्तर इदानीम् अहं किं वदामि अकारान्तोत्तरपदो द्विगुः स्त्रियाम् इष्टः इति वर्तते इति कृत्वा त्रिफलाशब्दस्य किमर्थं न भवति इति मम प्रश्नः खलु तर्हि गणे पाठः कल्पनीयः त्रिभुवनशब्दस्य पाठो नास्ति त्रिफलशब्दस्य पाठः कल्पितः त्रिभुवन अतएव मया त्रिफलाशब्दः न स्वीकृतः त्रिभुवनशब्दस्य पाठः अस्ति वा पाठो नास्ति चेत् किं कल्पनीयं तत् सः आकृतिगणः आकृतिगणत्वात् तत्र पादयामि इति आकृतिगणत्वात् पातया अथवा लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गयोः कः भेदः उभयथापि उत्तरपदस्य अवयवः इति कल्पनस्य असाधारणं प्रयोजनं नास्ति इत्यभिप्रायेण द्विपुरी इत्येकं रूपसिद्ध्यर्थं भवता एवं न व्याख्येयं किञ्च तावदेव तथा नास्ति प्रयोजनं यथा अहं लक्ष्यरूपं प्रयोजनं व्याकरणे लक्ष्यं मुख्यं तदेव प्रयोजनं दर्शयामि चेत् तन्न सिद्ध्यति इत्यस्य को अर्थः नासूया कर्तव्या यत्र अनुगमः क्रियते सम्यगेव परन्तु क्वचित् किञ्चित् वा व्यवस्था सिद्ध्यति खलु अत्र उत्तरपदत्वम् अकारान्तः अस्ति अतः किं सिद्धश्चेत् मनसः सन्तोषो भवति इत्युक्तौ तदर्थमेव अन्तः इति सूत्रभाष्यं पर्यालोचयतु तद्भाष्यपर्यालोचनया यद्यपि अत्र शब्दरत्ने उक्तमिति मया चिन्तितम् अत्र नास्ति अत्र समासान्तः इति विचारसन्दर्भे अन्ते अन्तः इति सूत्रद्वयमस्ति अस्माकम् अन्तः इति अष्टाध्याय्यां द्विवारम् आगच्छति तत्र द्विवारम् अन्तसूत्रं यद् वर्तते उभयत्रापि भाष्यकारैः अयमेव विचारः कृतः अयं विचारः कृतः यत्किमपि भाष्यं भवन्तः परिशीलयन्तु तद् अत्र अस्ति तत्र अत्र गोस्त्रियोरुपसर्जनस्य इति भाष्यमपि भाष्यस्यापि आशयः वर्णितः अन्तः इति सूत्रस्यापि भाष्यस्य आशयः वर्णितः उभयोः भाष्ययोः परिशीलनेन यः अर्थः लभ्यते तदत्र अत्र मया चिन्तितम् अत्र शब्दरत्ने अस्ति इति परन्तु समासान्ताः इति अवीभावप्रकरणे यदस्ति तत् पठन्तु भवन्तः सर्वे व्युत्पन्नः एव
इति कृत्वा स्वयं तत् ग्रन्थं पठितुं प्रभवन्ति। अत्र सिलेबस् मध्ये यदस्ति तदेव पठामः। तत्र दीक्षितानाम् आशयेन हा, विपुरी इत्यत्र हा, उत्तरपदस्य अवयवः एव भवेत् इति उक्तं। तद् उदाहरणमिति कथमिति न ज्ञातम्। इदानीं पुरशब्दः समासान्त पुरशब्दः पूः पुरौ पुरः तत्र रेफान्तशब्दः सः तस्य अकारान्तता कथमायाति समासान्तप्रत्यये कृते एव तावत् सम्यक्। इदानीं मम तस्य द्विगोः इति ज्ञीष् अपेक्षते इति नावि विपुरी इत्यादौ द्विगोः इति ज्ञीष् इत्युक्तं। ज्ञीप् वा ज्ञीप् द्विगोः इति ज्ञीप् अपेक्षते इत्युक्तं। द्विगोः इति सूत्रेण ज्ञीप् कदा सिद्ध्यति? न स्त्रियां वर्तमानः शब्दः अपेक्षते। अस्य स्त्रियां वर्तमानत्वं कथं गृहीतम् इति मया पृष्टं। तत् कुतः पदार्थस्य मातृशब्दः स्त्रियां कथं वर्तते इति पृच्छामि चेत् अहं मूर्खः। तत्र स्त्रीत्वं लोकादेव ज्ञायते। अत्र तु स्त्रीशब्दः द्विपुरशब्दः तदेव मया शब्दद्वयं स्वीकृतं। त्रिभुवनं द्विपुरी एकः शब्दः समानार्थकौ उभयत्र समाहार एव अर्थः। द्वयोः पुर्योः समाहारः त्रयाणां भुवनानां समाहारः। अत्र केनापि प्रकारेण लिङ्गभानं भवितुं नार्हति। तदर्थं वार्तिकेन काचित् व्यवस्था कृता। यः द्विगुसमासे यः उत्तरपदम् अकारान्तो भवति तत् स्त्रियां वर्तते इति सामान्यतः ग्रहणम्। इदं किं वाक्यं? लिङ्गानुशासनं वाक्यं। वार्तिकारस्य इति उच्यते लिङ्गानुशासनं वाक्यम्। अकारान्तोत्तरपदो द्विगु लिङ्गानुशासनमपि पाणिनिना कृतं। पाणिनिना एव लिङ्गानुशासने अकारान्तोत्तरपदो द्विगुः स्त्रियां भवति इत्युक्तं। तदेव वाक्यं स्वीकृत्य यदा आलोच्यते अयम् अकार उत्तरपद परन्तु विशिष्टात् चेत् समासान्तप्रत्ययो भवति। विशिष्टस्य अवयवो भवति चेत् किं स्यात्? द्विपुरा इति पुर् उत्तरपदं किं भवति तदा? पुर् इत्येव भवति। इति कृत्वा तस्य अकारान्तता नास्ति। अकारान्तता नास्ति चेत् भवतां स्त्रीप्रत्ययः तथा द्विगोः इति सूत्रस्य लक्ष्यं न स्यात्। द्विगोः इति सूत्रस्य लक्ष्यता सिद्ध्यर्थम् उत्तरपदस्य अयं समासान्तः अवयवः इति कल्पनीयं। तदा द्विगोः इति सूत्रस्य इदं लक्ष्यं भवति इति मनोरमाकाराणाम् आशयः। अतः उत्तरपदस्य अवयवे नापेक्षते इति। तदस्ति चेत् यद्यपि लिङ्गानुशासने वदति तदस्ति चेदपि अनेकत्र क्लेशः वर्तते इति कृत्वा तदाधारेण सूत्रस्य अर्थं मा परिवर्तयन्तु। कुतः तत् स्वीक्रियते चेदपि भवतां किमपि नूतनं प्रयोजनं न सिद्ध्यति। तदाश्रियमाणेपि लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गस्य इति स्वीकर्तव्यं। गौरवं जातं खलु इति शब्दरत्नकारस्य अवयवः। अत एव तेन किं कृतं? पूर्वपदे एव उत्तरपदस्य अलौकिकप्रक्रियावाक्ये एव प्रवर्तते। कथं योजितम्? अलौकिकप्रक्रियावाक्ये एव समासान्तः प्रवर्तते। कथं प्रवर्तते? उत्तरपदस्य अनन्तरं प्रक्रियावाक्यस्य अवयवत्वेन प्रवर्तते इति अक्षरार्थः योजनीयः। पङ्क्तिं पठन्तु। अलौकिकप्रक्रियावाक्ये प्रवर्तते इति योजनीयम्। अलौकिकप्रक्रियावाक्ये किं प्रवर्तते? समासान्तः प्रत्ययः प्रवर्तते। समासान्तः प्रत्ययः कुत्र प्रवर्तते? उत्तरपदस्य अनन्तरं प्रवर्तते। उत्तरपदस्य अनन्तरं प्रक्रियावाक् तदेव उत्तरपदस्य इत्यस्य अनन्तरम् इति शेषः। तत्र अनन्तरम् इति पदम् अध्याहर्तव्यं। प्रक्रियावाक्ये इत्यपि च अध्याहर्तव्यं। तर्हि सम्पूर्णं वाक्यं किं जातम्? अलौकिकप्रक्रियावाक्ये एव उत्तरपदस्य अनन्तरं प्रक्रियावाक्यस्य अवयवीभूय अयं समासान्तः प्रवर्तते इति अस्याः पङ्क्तेः अर्थो वक्तव्यः इति मनोरमाकारस्यापि अयमेव अभिप्रायः इति स्वकीयैः दृढतर शब्दैः एवमेव वदति। मनोरमा शब्दरत्नकारस्य इयं शैली वर्तते। उपदेशशब्दविचारे उपदेशशब्दस्य करणघयन्तत्वं वा भावघयन्तत्वं वा इति विचारे भावघयन्तः इति दीक्षितानां वादः, करणघयन्तः इति नागेशादीनां वादः। भाष्ये करणघयन्तत्वमेव उक्तं। तत् भाष्यं दीक्षितेनापि दृष्टं। तर्हि भवन्तः आद्योच्चारणम् इति साक्षात् भाष्यकारः उपदेशशब्दः करणघयन्तः इति वदति। भाष्यकारं तिरस्कृत्य भवद्भिः किमर्थं भावघयन्तः इत्युच्यते चेत् भाष्यस्य प्रौढिवादः। भाष्यं तु प्रौढिवादमात्रम् इति दीक्षितेन निराकृतं। प्रौढि नाम अहं भाष्यकारः, अहं प्रौढः, अहं मया उच्यते चेत् भवता श्रोतव्यमेव इत्यभिप्रायेण
प्रौढिवादशब्दस्य वस्तुतः सः अर्थः किम् अहम गुरुजी हूँ, गुरुजी जो बोलेंगे उनको सुनना है, गुरुजी गलत बोले सुनना है, इसको कहते हैं प्रौढिवाद। प्रौढिवादः तद् परन्तु मया तत् वक्तुं नारब्धम्। इदानीं भाष्यन्तु नागेशस्य तु रोचते, अतः वार्तिकृदुक्तन्यासीयार्थस्य कथञ्चित् सूत्रतोऽपि लाभसम्भवात् न्यासान्तरप्रवृत्तिस्ते वृथा इति प्रौढ्या बोधयितुम् एवं वादः प्रौढिवादः। वस्तुतः मनोरमाकारेण प्रौढिवादः मदुत्तरी पूर्वं मया यः अर्थः उक्तः तेन अभिप्रायेण प्रयोगः कृतः, परन्तु प्रौढिवादं सः प्रौढिवादो नास्ति, सिद्धान्त एव। तदर्थं प्रौढिशब्दः अत्यन्तं निपुणः इत्यर्थेऽपि प्रौढशब्दः अस्ति खलु, तदर्थं स्वीकृत्य एते योजयन्ति वार्तिकृदुक्तन्यासीयार्थस्य कथञ्चित् सूत्रतोऽपि लाभसम्भवात् न्यासान्तरप्रवृत्तिस्ते वृथा इति प्रौढ्या बोधयितुं, प्रौढ्या नाम अत्यन्तं सुगुणं युक्तम् इति बोधयितुं सः प्रौढिवादः। अत एव यत् प्रौढिवादः इति निराकृतं तदेव स्वीकर्तव्यमिति व्याख्याता विशदयति। मूलकारस्तु तेन अभिप्रायेण नोक्तवान्। अत्र तु स्वकीय उक्तं खलु स्वकीयबुद्धिचातुर्यं, तत् भाष्यम् अस्य न रुचिरमासीत्, अस्य तु तद् भाष्यं रुचिरमस्ति। अन्यः अतएव अस्य उपरि चित्रप्रभा इति एकं व्याख्यानमस्ति। अहं चित्रप्रभाम् अधिकं पश्यामि। चित्रप्रभा मनोरमाकारं समर्थयति। भैरवी इत्यादयः ग्रन्थाः किं पेरिशास्त्रिभिः लिखिताः ग्रन्थाः नागेशं समर्थयन्ति। तत् अनन्तरं ये समीचीनाः व्याख्यातारः केषाञ्चित् नागेशपक्षः रोचते, केषाञ्चित् दीक्षितपक्षो रोचते इति कृत्वा यदि उभयोः दीक्षितोक्तं सर्वथा दुष्टं चेत् एकस्य कथम् एकं तद् अनन्तरं सम्यक् भायात् इति कृत्वा स्वकीया बुद्ध्या प्रथमं ग्रन्थस्थं पठनीयं, स्वकीयबुद्ध्या आलोचनीयं। स्वकीयबुद्ध्या आलोच्यते चेत् सर्वं उक्तं खलु, अस्माभिः शास्त्रे किमपि नूतनं न क्रियते, इतरैः उक्तम् उत्सृष्टम् अस्माभिः किञ्चित् स्वीक्रियते। तत्र अस्माकं बुद्धेः कार्यमपेक्षते, तत् क्रमेण आगच्छति। उत्तरपदस्य अवयवीभूय समासान्तः प्रवर्तते इति वक्ष्यमाणत्वात् स च विभक्ते ततः परम् एकः तत्रैव प्रासङ्गिको नास्ति, यत् प्रकरणं प्राकरणिकं नास्ति, परन्तु प्रसङ्गाद्यः अंशः आगतः उत्तरपदस्य अवयवीभूय। इदं लिखितं खलु बहु जस् गोमत् जस् इति अलौकिकं विग्रहवाक्यं। द्वितीयं यत् जस् वर्तते तद् जस् इत्यस्मात् पूर्वं कप् प्रत्ययः समासान्तप्रत्ययः पूर्वं भवति वा अनन्तरं भवति वा इति शङ्का आरब्धा। पूर्वमेव भवति इति एके इत्युक्तं। तत् पुरस्तादिति स च विभक्तेः पुरस्तादित्येके, एके इत्यनेन अस्वारस्यं प्रकटयति इति शब्दरत्नकारः वदति। किम् अस्वारस्यम् इत्युक्तौ स्वयं वदति। पश्यतु इत्येके अत्र अरुचिबीजन्तु समासार्थवाक्यस्य अन्तः इति गोस्त्रियोः इति सूत्रस्थभाष्यस्य च भाष्यस्य वाच्यार्थविरोधः न हि सुब्रहितं समासार्थं किन्तु तद्विशिष्टमेव। प्रथमपक्षः दीक्षितस्यापि न सम्मतः, विभक्तेः पूर्वमेव कप्रत्ययो भवति इति तु दीक्षितस्यापि इष्टं नास्ति इति वदति। किमर्थम् इत्युक्तौ इदानीं तादर्थ्यात् ताच्छब्दम् इति गोस्त्रियोरुपसर्जनस्य इति भाष्ये उक्तम् इत्युक्तं। समासान्ताः इत्यत्र समासशब्देन समासाय यद्वाक्यम् अलौकिकं विग्रहवाक्यं तत् स्वीकर्तव्यम्। अत्र बहुजस् गोमत् जस् इति समासार्थं वाक्यं वा अथवा बहुजस् गोमत् इति समासार्थं वाक्यं वा? अलौकिकं विग्रहवाक्यं किम् खलु? बहुजस् गोमत् जस् इत्येव समासशब्दस्य अर्थः। समासाय यद्वाक्यं नाम किम्? अलौकिकं प्रक्रियावाक्यम्। अलौकिकं प्रक्रियावाक्यं द्वितीयसुब्रहितं वा विशिष्टं वा? तद् विशिष्टमेव इति वक्तव्यं। यदि भवन्तः समासान्तो नाम कः? समासस्य अन्तावयवः इति। अलौकिकं विग्रहवाक्यं बहुजस् गोमत् जस् चेत् तत्र चेत् समासः आरोप्यते, तत्र जसं मुक्त्वा समासत्वं नास्ति इत्यर्थः। रामशब्दे अकारः अत्र देशे राम इति पठ्यते, परन्तु शब्दस्तु राम इति खलु। राम इत्यस्मिन् रामत्वमेव नास्ति,
रामत्व घटत्वरूपधर्मः कुत्र अस्ति? घट इत्यत्र अस्ति वा? घट इति आनुपूर्वी विशिष्टे अस्ति। तद्वत् रामत्वं कुत्र अस्ति? अकार विशिष्टे अस्ति। उच्चारणं तु विलक्षणं। तत् मया तत् प्रान्तीयरीत्या विलक्षणाः विलक्षणानि उच्चारणानि भवन्ति, परन्तु धर्मस्तु कुत्र अस्ति? आनुपूर्वी पदार्थे इदं भवेत्, परन्तु रामत्वम् इति अस्माभिः रामत्वं किम् उच्यते? अस्माकम् इदं ज्ञायते वा? यद्यपि घटत्वं घटे भवति, अस्माकं भत्वं पदत्वम् इति तादृश शब्दवृत्तिधर्मोऽपि त्वप्रत्ययेन उच्यते। अतः रामत्वम् इति वक्तुम् अस्माभिः शक्यम्। अस्माकं रामत्वं शब्देपि अस्ति। सामान्यतः रामत्वं रामे भवेत् खलु, अर्थे। शब्दे रामत्वं नास्ति, परन्तु अस्माकं शब्दे रामत्वम् अस्ति। अतएव भत्वं पदत्वम् इति अस्माभिः व्यवह्रियते। अस्माकं तदर्थं वृद्धिरादि इत्यत्र उद्योते महान् विचारः कृतः। तत्र पश्यन्तु कथं तादृशव्यवहारः सङ्गच्छते इति। इदानीं बहुजस् गोमत् जस् इत्यस्मात् प्रागेव कप् क्रियते चेत् बहुजस् गोमत् इति समासाय यद्वाक्यं तन्न भवति इति कृत्वा अयं समासान्तोऽपि न स्यात्। तदा समासान्तो नाम समासार्थं यद्वाक्यं ततः परं यद्भवति तदेव समासान्तः। ततः पूर्वं क्रियते चेत् तस्य भाष्यकारेण तादर्थ्यात् ताच्छब्यम् इति अर्थम् उक्त्वा समासशब्दस्य यः अर्थः उक्तः सः तस्य अर्थस्य वाक्यार्थस्य इदानीं भङ्गः कर्तव्यः। नाम तत्र तादर्थ्यात् ताच्छब्देपि विभक्तेः त्यागः कर्तव्यः इति नूतना व्याख्या काचित् कल्पनीया। भाष्यकारैस्तु तन्नोक्तं तदेव वदति। अन्तः इति गोस्त्रियोरिति सूत्रस्थभाष्यस्य वाच्यार्थविरोधः। कथं वाच्यार्थविरोधः? न हि सुब्रहितं नाम द्वितीयसुब्रहितं जस् इति रहितं सुब्रहितं समासार्थं भवति। समासशब्दस्य समासार्थः समासाय इत्युक्तं। समासार्थं किं वाक्यं भवति? विशिष्टमेव भवति इति कृत्वा तादर्थ्यात् ताच्छब्दमिति यः अर्थः उक्तः तेन सह विरोधः अस्ति इत्यभिप्रायेण विभक्तेः पुरस्तादित्येके इति एके इत्यनेन सः मम सम्मतो नास्ति इत्यनेन सूचितम्। किञ्च ततः पूर्वं कपि इदानीम् एकं लक्ष्यदोषमपि अयं योजयति। बहुचर्मिका खलु? बहुचर्मिका। किञ्च ततः पूर्वं कपि ततः समाससंज्ञायां सुब्लुकि तापि बहुचर्मिका इत्यादौ आपः सुपः परत्वाद् इत्वानापत्तिः तत्र विभक्त्यन्ते अन्यपदार्थबोधकत्वारोपेण तदन्ते असत्वात् सुब्लुकः पूर्वं तावन्तात् ताबिति वक्तुम् अशक्यम्। शब्दरत्नग्रन्थः अत एव क्लिष्टः। शब्दशैलीपि तथा भवति। किं विवक्षति इति हठात् किं विवक्षति इति न ज्ञायते, परन्तु सावधानं पठ्यते चेत् बहु स्वारस्यं वदति। शब्दरत्न शेखरापेक्षया शब्दरत्ने अनेके नूतनाः अंशाः प्रतीयन्ते, परन्तु तत् सावधानं पठनीयं। ततः पूर्वम् अपि इदानीं किं वदति? बहुचर्मि एवं पुरस्तादित्येके इति पक्षे बहुचर्मिका इत्यत्र लक्ष्यदोषोऽपि आयाति इति योजयति। कथम् इत्युक्तौ एतत् स्थले बहुचर्मिका खलु? गोमत् निष्कास्य चर्म इति स्थापयन्तु। बहु जस् चर्म जस्। इदानीमपि पुरस्तादित्येके इति पक्षे किं कर्तव्यं? कब् जस् इत्यस्मात् प्राक् कप् प्रत्ययः कर्तव्यः। कप् प्रत्यये कृते ततः पूर्वं कपि नाम बहु जस् चर्म का जस् इति वर्तते। कपि ततः इदानीं समाससंज्ञा कर्तव्या। नाम तद्धित पूर्वम् उक्तं खलु? ततः पूर्वं कपि ततः समाससंज्ञायाम् इदानीं समाससंज्ञा कर्तव्या। कब् विशिष्टस्य अथवा कब् रहितस्य सोऽपि विचारः समासान्तः इति सूत्रे अस्ति। कुत्र? इदानीं मया ह्यः किञ्चित् उक्तम्। इदानीं समाससंज्ञा यत्र समासान्तः क्रियते तद्विशिष्टस्य कर्तव्यं वा तद् रहितस्य पूर्वभागस्यैव कर्तव्यं वा इति विचारः पक्षद्वयमपि अस्ति। तद्विशिष्टः कुतः समासान्तः इत्युच्यते? तद्विशिष्टस्य क्रियते चेत् साक्षात् अयम् समासस्यैव अन्तो भवति इति। तथा मास्तु पूर्वस्य अन्त्यशब्दस्तु द्वन्द्वान्ते श्रूयमाणमिति योजयन्तु इति। अत्र यत्र पक्षद्वयेपि दोषो नास्ति, यथा कथञ्चित् वक्तुं शक्यते चेत् तत्र शास्त्रकाराणां निर्बन्धो न भवति। ततः पूर्वं कपि ततः समाससंज्ञायां सुब्लुकि इदानीं किं कृतं? बहु जस् चर्म कप् जस् इति वर्तते। इदानीं
इदानीं तादृश जस् विशिष्टस्य समाससंज्ञा कृता कपि मध्ये आगतम् अतः कप् विशिष्ट मया तदर्थं उक्तं कप् विशिष्टस्य वा भवतु कप् रहितस्य वा भवतु बहु पुनः सुबन् समासत्वं तु पदयोरेव सुप्सुपा खलु ता समासत्वं तु शुभ अपेक्षते बहु जस् गोमत् कप् बहु जस् चर्म कप् जस् इति वर्तते इदानीं बहु इत्यस्य गोमत् बहु जस् गोमत्का जस् गोमत्का न चर्मका जस् इति वर्तते इदानीं विशिष्टस्य प्रातिपदिकसंज्ञा समासः समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्ववशात् सुब्लुक् अतः समाससंज्ञायां प्रातिपदिकसंज्ञायां सुब्लुकि विशिष्टात् इदानीं खलु इदानीं समासे कृते अन्यपदार्थः स्त्रीत्वं वर्तिपदार्थस्तु चर्मशब्दः नपुंसकलिङ्गः इति कृत्वा वर्तिपदार्थस्तु स्त्रीलिङ्गो नास्ति अन्यपदार्थः बह्व्यः बहूनि चर्माणि यस्यां शालायाम् इति स्वीकुर्वन्तु अन्यपदार्थ यदा समासः कृतः तदा स्त्रीत्वभानमस्ति इदानीं विशिष्टात् टाप् प्रत्ययो जातः विशिष्टात् टापि बहुचर्मिका इत्यादौ बहुचर्मिका इदानीं बहुचर्मिका इति रूपं तत्र किं भवति प्रत्ययस्थात् कात् पूर्वस्यात् बहुचर्म का प्रत्ययस्थात् कात् पूर्वस्यात् यदाप्यसुभः इत्यनेन इत्थं कर्तव्यं परन्तु तेन सूत्रेण इत्थं कर्तुम् एकः निर्बन्धः अस्ति स आप् सुपः परो न चेत् स आप् सुपः परो न चेत् अत्र सुपः परो जातः स आप् उतः बहु जस् चर्म कप् जस् आ सुप्लुक् जातः इदानीम् अयं यः टाप् प्रत्ययः सुपः परो जातः इति कृत्वा सुपः परो भवति चेत् इत्वन्न भवति इति तया परिभाषया तेन सूत्रेण उच्यते इति कृत्वा बहुचर्मिका इत्यादौ आपः सुपः परत्वात् इत्वन्न स्यात् अवगम्यते वा गृहीतं वा भवता गृहीतं न गृहीतं गृहीतं चेत् भवता वक्तव्यं भवान् अत्र आगच्छतु तत्र अत्र दर्शयित्वा वदतु न अत्र दर्शयित्वा वदतु तस्य स्थाने गोमत् इति निष्कास्य चर्म इति लिखतु शब्दरत्नम् एवमेव पठनीयं तत् गोमत् इति निष्कास्य चर्मन् इति समीचीनं चर्म इति तु तदेव अस्ति खलु एकः कोऽपि ग्रन्थः क्लिष्टो न भवति पठ्य बुद्धिः तत्र स्थाप्यते चेत् सर्वं सुलभं भविष्यति परन्तु तत्र क्लेशः कः इत्युक्तौ मतिः न तिष्ठति इत्येव क्लेशः मतिः तिष्ठति चेत् सर्वोऽपि अंशः अत्यन्तं सुलभो भविष्यति इदानीं किं कृतं जस् बहु जस् चर्मन् का जस् टाप् इति ब्राकेट् करोतु अनन्तरम् आगच्छति बहु जस् चर्मन् का जस् इत्यत्र इदानीं पूर्वमेव इदानीं समासस्तु कस्य विशिष्टस्य कर्तव्यं सुबन्त सुप्सुपा खलु समासः अतः विशिष्टस्य समासः जातः समासे जाते भवानेव वदतु भवानेव अत्र समासः कस्य भवति बहु जस् चर्मन् का जस् इत्यस्य समासः भवति तर्हि समासत्वात् प्रातिपदिकसंज्ञा विशिष्टस्य प्रातिपदिकसंज्ञायां तदुभयं गतं तदपि रौण्ड् करोतु यत् गतं समासत्वात् इदं गतं किं वर्तते बहु चर्मन् का इति विशिष्टात् इदं बहु चर्मन् का इति समासो जातः इति कृत्वा इदं स्त्रीलिङ्गे वर्तते इदानीं स्त्रीत्वभानमस्ति इति कृत्वा टाप् प्रत्ययो जातः बहु चर्मन् टा बहुचर्मन् आ मध्ये इदानीं सुप् आगतम् अन्तर्वर्ति विभक्त्या अन्तर्वर्त्या सुपः परः अयं टा इति कृत्वा अत्र इत्वन्न स्यात् परस्तात् इत्युच्यताम् इदं जस् टापः बहु जस् चर्मन् जस् का इति स्थाप्यताम् सुपः परो नास्ति मध्ये ककारेण व्यवधानम् आगतम् इदम् अयमेव ककारः पार्श्वे स्थाप्यते जस् जस् अनन्तरं का लिखतु इदानीम् एवं क्रियते अत्र का नास्ति चेत् सुपः परो नास्ति टाप् सुपः परो नास्ति ककारात् परः अस्ति इति कृत्वा द्वितीयपक्षे बहुचर्मिका इत्यत्र दोषो नास्ति अत्र तु पक्षे बहुचर्मिका इत्यत्र दोषोऽपि आयाति इति वदति
किंच ततः पूर्वं कपि ततः समाससंज्ञायां सुब्लुकि टापि बहुचर्मिका इत्यादौ आपः सुपः परत्वात् इत्वानापत्तिः तत्र विभक्त्यन्ते अन्यपदार्थबोधकत्वारूपेण तदन्ते असत्वात् कुतः अलौकिक प्रक्रिया अयं नियमः एकार्थी भावः खलु समासे एकार्थी भावोऽपि अस्माभिः अलौकिक प्रक्रिया वाक्ये एव आरोप्यते नाम बहु जस् चर्मन् जस् इत्यत्र इदमेव अलौकिक प्रक्रिया वाक्यम् इदं निश्चितम् अलौकिक प्रक्रिया वाक्यम् उपविशतु अलौकिक प्रक्रिया वाक्यं नाम किं विभक्ति रहितं नास्ति विभक्ति सहितम् इतः स्त्रीत्वं अलौकिक प्रक्रिया वाक्ये एव एकार्थी भावः आरोप्यते इत्यस्य को अर्थः विभक्ति विशिष्टे एव स्त्रीत्वभावमस्ति इत्यर्थः चेत् विभक्तिरहिते स्त्रीत्वभावं नास्ति इति कृत्वा तत्र इदं वस्तुपि न सिद्ध्यति इति वदति तत्र विभक्त्यन्ते अन्यपदार्थबोधकत्वारूपेण तदन्ते असत्वात् सुब्लुकः पूर्वं ताबन्तात् टाबपि वक्तुम् अशक्यम् इदम् भवन्तः टाप् अत्र बहुचर् इत्वानापत्तिः इति प्रथमं दूषणं कृतम् अत्र बहुचर्मिका इत्यत्र टाबपि न प्राप्नोति इति वदति कुतः टाप् कदा भवति स्त्रीत्वभानमस्ति चेदेव टाप् भवति खलु स्त्रीत्वभानं पूर्वमेव अपेक्षते स्त्रीत्वभानार्थं प्रथमं तत्र एकार्थी स्त्रीत्वं तु अन्यपदार्थः वर्तिपदार्थस्तु स्त्रीपदार्थो नास्ति इति कृत्वा अन्यपदार्थः नामकः एकार्थी भावेन साधनीयः एकार्थी भावश्च कुत्र क्रियते अलौकिक प्रक्रिया वाक्ये क्रियते अलौकिक प्रक्रिया वाक्यं च किं बहुजस् चर्मन् जस् इति इदानीं विभक्ति रहिते इदानीं बहुचर्मका इत्यत्र तद्रहितं बहुचर्मका इति स्वीकर्तव्यं तत्र तु स्त्रीत्वम् आरोपयितुमेव न शक्यते कुतः तद् अलौकिक विग्रहवाक्यमे विभक्तिरहितम् अलौकिक विग्रहवाक्यं नास्ति यथा उक्तं खलु राम इत्यस्मात् यः अर्थः बोधनीयः तद् राम इत्यस्मात् नावगम्यते यद्यपि लोके तद् भेदो न ज्ञायते अस्माकं कुतः प्रान्तीयभाषासु तथा प्रयोगः अस्ति इति कृत्वा राम इत्यस्य रामः इत्यस्य भेदो न ज्ञायते तद् भाषान्तरसहकारवशात् वस्तुतः केवलं संस्कृतभाषामेव वयं यदा आलोचयामः एकदेशात् सः अर्थः न बुध्यते खलु अत एव इतरेषां तथा न प्रतीयते इत्येव स्वीकर्तव्यं तद्वद् विशिष्टे तद् समास तद्रहिते तत्र एकार्थी भावोऽपि आरोपयितुं न शक्यते एकार्थी भावः तत्र स्त्रीत्वभावमेव नास्ति स्त्रीत्वभावं नास्ति चेत् टाबपि भवितुं नार्हति इति तदपि दूषणं वक्तुं शक्यते अतः पुरस्तात् अत्र यदि जसः पूर्वं यदि कप् प्रत्ययः क्रियते चेत् अत्र एकः दोषः द्वितीयः दोषः कः आसीत् इति मया न ज्ञातम् अत्रैव आगच्छतु पुनः आगच्छतु अन्ते किमस्ति टाब् अस्ति तद् हस्तेन आच्छादय तद् अन्यथा मार्जिन् करोतु इदानीम् अयं टाप् प्रत्ययः विशिष्टात् अपेक्षते इदानीं बहुजस् चर्मन् मध्ये का लिखतु इदानीं समासार्थं वाक्यं किमस्ति बहुजस् चर्मन् कजस् जस् जहाँ अलौकिक विग्रहवाक्ये एव एकार्थी भावोऽपि आरोप्यते इत्यस्य कुत्र आरोप्यते अलौकिक विग्रहवाक्ये एकार्थी भावो अलौकिक वाक्ये कस्मिन् वाक्ये आरोप्यते इत्यर्थः बहुजस् चर्मन् काजस् इत्यस्य उपरि आरोपणीयम् एकार्थी भावः इदानीम् एकार्थी भावः परन्तु ततः प्राक् बहुजस् कर्मन् का इत्यत्र तु एकार्थी भावः आरोपयितुं न शक्यते सः अलौकिक विग्रहवाक्यं नास्ति खलु अलौकिक विग्रहवाक्यं तत् सहितमेव बहुजस् चर्मन् का इति अलौकिक विग्रहवाक्यम् अर्धम् अलौकिक राजन्यस् कुमारी राजन्यस् पुरुषा सु इति अलौकिक विग्रहवाक्यं राजन्यस् मात्रं केवलं राजन्यस् पुरुषा इति अलौकिक विग्रहवाक्यं भवति वा अत्र स्वार्थिके अस्ति चेत् न भवितुं शक्नोति न अत्र कन् प्रत्ययः स्वार्थिके अस्ति चेत् अलौकिक विग्रहवाक्ये अत्यन्तं दुष्टं मनोरमाकारः स्वयं वदति सुबन्तात् तद्धितोत्पत्तिः वक्तुमेव न शक्यते सुबन्तादेव खलु तद्धितः उत्पद्यते पूर्वमेव सुप्रत्ययः अपेक्षते सुबन्तात् खलु पौदुक्तं तु अग्रे शब्दरत्नकारः वक्ष्यति इदानीं यदा वयं मनोरमाग्रन्थम् आलोचयामः बहुजस् अलौकिक विग्रहवाक्यं नास्ति इति कृत्वा तत्र एकार्थी भावोऽपि नास्ति एकार्थी भावो नास्ति चेत् तत्र स्त्रीत्वस्यापि आरोपः अन्यपदार्थः खलु स्त्री
तदत्र भानं नास्ति स्त्रीत्वभानं नास्ति चेत् टाप् अपि नागच्छति भवन्तः पूर्वं किं कृतवन्तः टाप् भवति इति सिद्धवत् कृत्य इत्थं न भवति इत्युक्तम् अग्रे किमुच्यते सः टाप् अपि न भवति बहुचर्मिका इत्यत्र दोष टाप् अपि टाप् नास्ति चेत् इत्थं सुतरां न भविष्यति इत्यर्थः अवगतं वा परस्तादिति पक्षे अतः अस्मिन् पक्षे मूलकारस्य अस्वारस्य आधिक्यं वर्तते इति कृत्वा एके इति शब्देन प्रयोगः कृतः परस्तादिति पक्षे तु न च इति पक्षे तु इति मूलं पठतु परस्तादिति पक्षे तु तद्धितान्तत्वात् सुब्लुकि पुनः सुपि च अकृते समास इति सिद्धान्तः अयं पक्षोऽपि किञ्चित् यदि अतः एतावता पुरस्तादिति पक्षे दोषः वर्तते इति कृत्वा परस्तादिति पक्षः स्वीकर्तव्यः परन्तु परस्तादिति पक्षे बहु क्लेशः आगच्छति बहु जस् चर्मन् जस् का एकः आगच्छति पुनः तत्र का इति अग्रे लिखिते भवान् आगच्छति ते केवलं तत्र का निष्कासयतु अत्र का लिखतु समी इदानीं बहु जस् कर्मन् चर्मन् जस् का इति वर्तते एवं वर्तते चेत् इदानीं विशिष्टः तद्धितान्तः समासान्तः इति कृत्वा मूलकारेण किम् उक्तं बहु जस् चर्मन् जस् का जर्मन् इति स्थाने गोमत् इति लिखतु तदपि चर्मन् इत्यपि भवितुमर्हति उभयं लिखतु गोमत् उपरि का चर्मन् इत्यपि लिखतु अन्यत्र स्वीकर्तव्यम् इदानीं बहु जस् चर्मन् जस् का इत्यत्र किं जातं का इत्यस्य विशिष्टस्य किमस्ति तद्धितान्तत्वमस्ति तद्धितान्तत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञायां सुबोधातु प्रातिपदिकयोः इत्यनेन सुब्लुक् पङ्क्तिः का पुनः तद्धितान्तत्वात् सुब्लुक् कृतम् इदानीं तद्धितान्तत्वात् प्रातिपदिकसंज्ञा कृता प्रातिपदिकसंज्ञायां कृतायां कार्यद्वयं प्रातिपदिकसंज्ञा भवति चेत् सुब्लुक् भवति विशिष्टात् सुबपि भवति प्रातिपदिकसंज्ञायाः प्रयोजनद्वयं खलु तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञा यदा कृता बहुजस् गोमत् बहुजस् चर्मन् जस् का इत्यस्य तद्धितान्तसंज्ञायां सुब्लुक् यथा भवति तथा विशिष्टात् सुबपि भवति परन्तु किं कृतं प्रातिपदिकसंज्ञायाः यत् प्रयोजनद्वयं तत्र एकं कार्यं कृतं किं बहुजस् चर्मन् जस् का इत्यत्र सुब्लुक् क्रियते विभक् विशिष्ट प्रातिपदिकसंज्ञायाः एव द्वितीयं प्रयोजनमस्ति सुबुत्पत्तिः विशिष्ट एकं सु लिखतु का इत्यनन्तरं तत् न उत्पद्यते तत् कार्य तस्याः एव संज्ञायाः प्रयोजनद्वयमस्ति चेदपि एकं कार्यं क्रियते द्वितीयं कार्यं तु न क्रियते अत्र लुक् क्रियते लुकं सुप्रत्ययस्य उत्पत्तिम् अकृत्वा बहु गोमत् इति वर्तते अकृते तत्र तद्धितान्तत्वात् सुब्लुकि पुनः सुपि च अकृते इदानीम् अस्य एतावता समाससंज्ञा न कृता खलु इदानीं तद्धितान्ते एव पुनः सुपि च अकृते बहु गोमदित्यस्य समाससंज्ञा क्रियते कृतायां समाससंज्ञायां समासान्तः प्रवर्तते समास अलौकिकप्रक्रियावाक्य इदं सर्वम् अलौकिकप्रक्रियावाक्येव अत्रैव बहु गोमत् इत्यस्य बहु जस् गोमत् जस् सु इत्यस्य प्रथमं सुन बहु जस् गोमत् जस् का इत्यस्य तद्धितान्तसंज्ञा तद्धितत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुब्लुक् अनन्तरं बहु गोमत् इत्यस्य समाससंज्ञा अलौकिकप्रक्रियावाक्ये एव समाससंज्ञानन्तरं समासान्तप्रत्ययः अनन्तरं विशिष्ट अनन्तरं विभक्त्युत्पत्तिः इत्युक्तम् इदानीं झटिति मम सन्देहो भवति बहु जस् गोमत् जस् का इत्यस्याम् अवस्थायां तद्धितान्तत्वात् प्रातिपदिकसंज्ञा कृता यदा सुब्लुक् कृतः सुब्लुकि कृते प्रातिपदिकसंज्ञायाः यदा प्रयोजनद्वयमस्ति प्रयोजनद्वये भवता एकमेव कृतं द्वितीयं किमर्थं न कृतं तदर्थं किमर्थं स्थगितं तत् स्थगयित्वा समाससंज्ञा कृता समासान्तत्वात् कप्रत्यय समासत्वात् कप्रत्ययः कृतः अनन्तरं विशिष्टात् पुनः इदानीं समासान्तत्वात् प्रातिपदिकत्वं स्वीकृत्य विशिष्टात् विभक्तिः क्रियते इति अत्र कप्रत्ययः तु पूर्वमेव आसीत् तर्हि समासत्वात् प्रातिपदिकसंज्ञां कृत्वा पुनः कप्रत्ययः कथं क्रियते अत्र तद्धितान्तत्वात् कप्रत्ययस्य तद्धितान्तत्वात् परस्तादिति पक्षे परस्तादित्यस्य कः अर्थः
कप्रत्ययात् तद्धितान्तत्वं कृतम् इदानीम् अस्य कदा कप्रत्ययो भवति पूर्वं सम्यक् पृष्टं पूर्वमेव अलौकिक अतएव खलु बहुकोमत्का इति वयं प्रयोगदशायां परिनिश्चितदशायां पश्यामः अलौकिकविग्रहवाक्ये कीदृशी स्थितिरस्ति बहु इदानीं तदेव खलु सः पृच्छति समासत्वं विना कथं कप्रत्ययो जातः तदर्थं समासं विना कप्रत्ययः कृतः कुतः उत्तरपदस्य अवयवीभूय प्रवर्तते उत्तरपदस्य अवयवीभूय बहुजस् गोमत् जस् का इति जातं तद्धितान्तत्वात् प्रातिपदिकसंज्ञा कृता इदानीं तस्य केन वाक्यं श्रोतव्यं खलु तद्धितान्तत्वात् मया समासान्तसंज्ञैव न कृता तद्धितप्रत्ययः तद्धितगणे तद्धिताधिकारे तस्य पाठः वर्तते इति कृत्वा तद्धितप्रत्ययः सः तद्धितान्तत्वात् प्रातिपदिकसंज्ञा कृता समासान्तसंज्ञा कृता वा पश्चात् इदानीं सः समासान्तः इति मया कथं ज्ञायते कृतस्तु तद्धितप्रत्ययः सः समासान्तः इति कदा सः समासान्तः कदा भवति यदा समाससंज्ञा अस्ति तदा एव खलु समासान्तः एतावत्पर्यन्तं तस्य समासत्वमेव नास्ति कप्रत्ययस्तु भवति कुतः तद्धितप्रत्ययः खलु तद्धितप्रत्ययः सुबन्तात् भवति इति कृत्वा बहुजस् गोमत् जस् इत्यस्मात् भवति मनोरमाकारेण तद्धितप्रत्ययः कस्मात् भवति सुबन्तात् भवति अतः बहुजस् गोमत् जस् का इति जातम् इदानीम् अस्य समासत्वं ज्ञातव्यं समासान्तत्वमपि केवलं तद्धितत्वमेव न समासान्तत्वमपि ज्ञातव्यं तदर्थं किं कर्तव्यं पूर्वस्य समासज्ञानमपेक्षते परन्तु पूर्वस्य समासज्ञानं कथम् आगतम् अतः तेन किम् उक्तं बहुजस् गोमत् जस् का इत्यस्याम् अवस्थायां प्रातिपदिकसंज्ञां कृत्वा प्रातिपदिकसंज्ञायाः प्रयोजनं यत् लुकं कृत्वा विशिष्टात् शुभम् अकृत्वा मया प्रथमं प्रातिपदिकसंज्ञा तत्र समाससंज्ञा क्रियते तस्य बहु गोमत् इत्यस्य बहु का इत्यस्य विशिष्टस्य करोतु तद्रहितस्य करोतु तत्र कोऽपि विशेषो नास्ति बहु गोमत् इत्यस्यैव स्वीकरोतु इदानीं बहु गोमत् इत्यस्यैव समाससंज्ञा क्रियते चेत् तत् समीपे यः वर्तते सः समासान्तो भविष्यति इत्यभिप्रायेण व्याख्यातं खलु इदानीम् अत्र प्रश्नः सः नास्ति भवद्भिः प्रातिपदिकसंज्ञायाः यत् प्रयोजनद्वयं तत् प्रयोजनद्वयमध्ये एकमेव प्रयोजनं संसाध्य द्वितीयं प्रयोजनं स्थगितं न कृतं किमर्थं न कृतम् इति प्रश्ने समाधानं वदति ग्रन्थकारः मनोरमा शब्दरत्नकारः वदति न च विशिष्टस्य सुबन्तत्वाभावेन सुबन्तत्वात् तद्धितः इति सिद्धान्तविरोधः तेषाम् अतिरिक्तार्थाभावेन परिपूर्णं पदमिति न्यायाविषयतया तस्य सिद्धान्तस्य समासान्तविषये अभावात् इदानीम् अत्रापि पूर्ववदेव मनोरमाकारीयसिद्धान्तात् स्वकीयसिद्धान्ते आकृष्य आनयति अत्रापि स्वगुणे किञ्चित् अस्वारस्यं वर्तते पूर्वं मनोरमाकारेण किम् उक्तं सुबन्तात् तद्धितोत्पत्तिः इति अतः सुबन्तात् तद्धितोत्पत्तिः नाम भवता बहुजस् गोमत् जस् इत्यस्मादेव कप्रत्ययः अत एव एके इत्यनेन स्वकीय अस्वारस्यं प्रदर्शितं तन्मते सुबन्तात् तद्धितोत्पत्तिः इति नियमानुसारेण बहुजस् गोमत् जस् का जस् इत्यस्मादेव सुबन्तादेव तद्धितप्रत्ययः उत्पद्यते इति स्वीकर्तव्यं न कप्रत्ययः पर एव भवति परन्तु तत्र क्लेशः कः इत्युक्तौ अयं यः कप्रत्ययः अयम् अत्यन्तस्वार्थिकः मया ह्यः उक्तं अत्र सुबन्तात् तद्धितोत्पत्तिः इति न प्रवर्तते यतः स्वार्थिकस्तु कञ्चन अर्थविशेषं द्योतयति इति कृत्वा सः बाह्यो भवति पदार्थापेक्षया अयं बाह्यो भवति इति अयम् अत्यन्तस्वार्थिकः यः सः प्रथमकुक्षौ आगच्छति इति कृत्वा किं स्वार्थे एव आगच्छति स्वार्थद्रव्यलिङ्गसङ्ख्याकारकेषु स्वार्थे एव आगच्छति इति कृत्वा अस्य अत्र सुबन्तात् तद्धितोत्पत्तिः कुतः सुबन्तात् तद्धितोत्पत्तिः इति न सूत्रमस्ति न वार्तिकमस्ति न वा भाष्यकारवचनमस्ति इदं तु न्यायसिद्धं कथं न्यायसिद्धम् इत्युक्तौ एवमेव स्वार्थे परिपूर्णम् अर्थान्तरमुपसङ्क्रामति स्वयं तीर्णः परान्तारयति इति न्यायेन प्रथमं पदं संस्कृतं भवति चेत् संस्कृतमेव पदं पदान्तरेण सम्बध्यते इति अत एव अस्माकं प्रातिपदिके लक्षणः नास्ति परिभाष्यचन्द्रशेखरः कश्चित् पठितो वा तत्र एका गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति एका परिभाषा वर्तते तस्यां परिभाषायां नागेशेन व्यवस्थापितं
अस्माकं लक्षणा अस्ति खलु लक्षणा कदापि प्रातिपदिकार्थे लक्षणा न भवति इति व्यवस्था विद्यते कुतः प्रातिपदिकस्य अर्थे अस्माकम् अनुपपत्तिरेव नास्ति प्रातिपदिक पदे एव लक्षणा कुतः पदमेव पदान्तरेण सम्बध्यते प्रातिपदिकं कदापि प्रातिपदिकान्तरेण वा अन्येन वा न सम्बध्यते इति कृत्वा प्रातिपदिकावस्थायां लक्षणाय अनुपपत्तिज्ञानमेव न भवति अतः अनुपपत्तिज्ञानं कदा भवति इदम् अन्येन युक्तं चेत् यष्टिः प्रवेशय इति मया उक्तं यष्टि दण्डान् प्रवेशय इति दण्डान् प्रवेशय इत्युक्तौ दण्डानां प्रवेशन दण्डाः अचेतनाः जडभूताः तेषां प्रवेशनकर्तृत्वं न सम्भवति इति कदा ज्ञायते प्रवेशनक्रियायाम् अन्वये सति खलु इतरपदार्थेन अन्वये सति दण्डान् इति दण्डानां प्रवेशनकर्तृत्वं न सम्भवति इति कृत्वा दण्डशब्दस्य दण्डधरे लक्षणां स्वीकृत्य दण्डधरान् प्रवेशय इति वाक्यस्य अर्थः वक्तव्यः इदम् अनुपपत्तिप्रतिसन्धानं कदा जातम् इतरेण अन्वये सत्येव केवलं दण्डान् इत्युच्यते चेत् अनुपपत्तिः कापि नास्ति अतः इतर परन्तु इतरेण सह अन्वयार्थं प्रथमम् अस्य शब्दस्य अर्थस्तु ज्ञातव्यः खलु अस्य शब्दस्य अर्थः कथं ज्ञातव्यः स्व अत्र द्रव्यलिङ्गसङ्ख्याकारक कारकप्रयुक्तैः कार्यैः तत् संस्कृतं चेत् अयं दण्डशब्दस्य कः अर्थः इति प्रथमं ज्ञायते दण्डशब्दस्य अर्थे ज्ञाते इतरेण यदा अन्वयः क्रियते तदा विरोधप्रतिसन्धानं भवति इति स्थितिरस्ति अतः इतरस्य अन्वयः कदा पदावस्थायामेव इति अस्माकं स्थितिरस्ति एवमेव इदं स्वीकृत्य अतः तद्धितप्रत्ययः यः वर्तते तत् सुबन्तात् किमर्थं भवति इत्युक्तौ यदा अयं उदाहरणार्थम् अश्वकः अश्व इव अश्वकः कुत्सितः अश्वः अश्वकः इति वक्तव्यम् अश्वकशब्दः भवताम् अश्व एव न ज्ञायते चेत् कुत्सितः अश्वः इति कथनेन कः उपयोगः भवताम् अश्वशब्दस्य अयमर्थः तदि अश्वशब्दः भवतां प्रसिद्धः वृषाकपिः इत्यस्य कः अर्थः केषाञ्चित् ज्ञायते हरविष्णु वृषाकपि हरिविष्णु हरविष्णु वृषाकपि इति कौमुद्याम् उक्तं कुत्र वृषाकप्यग्निकुसितकुसजानाम् उदात्तः इत्यनेन वृषाकपिशब्दस्य हरविष्णु वृषाकपि इत्युक्तम् अमरवशात् उक्तं परन्तु सः प्रसिद्धः नास्ति यदि शब्द पदार्थे एव न ज्ञायते सः हरशब्दे वृषाकपिशब्देन कति व्यक्तयः उच्यन्ते किं लिङ्गमुच्यते किं कारकमुच्यते इति ज्ञानं नास्ति चेत् इदं सर्वम् इदमेव खलु तत्र द्रव्यं किं नाम आश्रय धर्मः कः आश्रयीभूतपदार्थः कः तत्र किं लिङ्ग कस्मिन् लिङ्गे वर्तते संख्या का किम् अतिरिक्तं किं कारकम् एतम् इदं न ज्ञायते चेत् पदार्थेव न ज्ञातः इति कृत्वा एतैः पञ्चभिः कार्यैः संस्कृत एव प्रथमं परिपूर्णं भवति इति कृत्वा अवश्यं तत् सुबन्तमेव भवति इति जातम् इत्यभिप्रायेण न्यायसिद्धः अर्थः इति वदन्ति परन्तु सः न्यायसिद्धः अर्थः अत्र नैव आगच्छति कुतः अयं प्रथमे उक्तरीत्या अयम् अत्यन्तस्वार्थे एव आगमिष्यति अतः स्वार्थे एव आगमिष्यति इति कृत्वा अत्यन्तस्वार्थः स्वार्थः इत्यस्य भेदो नास्ति इति कृत्वा अत्यन्तस्वार्थे आगमिष्यति इति कृत्वा इदम् अतः प्रागेव भविष्यति इति वदति अतः वक्तुं किं वाञ्छति समासान्तविषये ज्ञाप्रातिपदिकादित्यधिकारो नास्ति समासान्तः यः प्रत्ययः सः प्रातिपदिकात् भवति इति कोऽपि निर्बन्धो नास्ति भवता किम् उक्तम् एतावत्पर्यन्तं स एव कलहः आसीत् इदानीं का इत्यस्य प्रातिपदिकत्वं वा अस्य समासत्वं वा इति मया इदमेव उक्तं पूर्वस्य परस्य इत्यस्य समाससंज्ञायां प्रयोजनमेव नास्ति कुतः तत्र समासान्तविषये ज्ञाप्रातिपदिकादित्यधिकार एव न सम्बध्यते ज्ञाप्रातिपदिकादित्यधिकारो न सम्बध्यते चेत् नाम समासान्तप्रत्ययोत्पत्त्यर्थं तस्य प्रातिपदिकज्ञानमेव नापेक्षते यदा प्रातिपदिकज्ञानं नापेक्षते तत् पूर्वभागस्य समासो वा भवतु विशिष्टस्य भवतु समाससंज्ञा भवता किं सम्पादनीयं प्रातिपदिकसंज्ञा सा प्रातिपदिकसंज्ञा एव नापेक्षते समासान्तप्रत्ययोत्पत्त्यर्थं चेत् तस्य समासो भवति चेत् कः विशेषः अतएव तत्र आदरो नास्ति शास्त्रकाराणाम् इत्युक्तम् पश्यन्तु एवञ्च तेषाम् अतिरिक्त अर्थाभावेन परिपूर्णं पदमिति न्याय अविषयतया तस्य सिद्धान्तस्य समासान्तविषये अभावात् इदं गृहीतम् एवञ्च समासान्तेषु
ज्ञाप्रातिपदिकात् इत्यस्य असंबन्ध एव तस्याम् अवस्थायां वाक्यस्य प्रातिपदिकत्वा अप्रातिपदिकत्वात् वा अप्रातिपदिकत्वात् भवेत् तस्याम् अवस्थायां वाक्यस्य ज्ञाप्रातिपदिक एवञ्च समासान्तेषु ज्ञाप्रातिपदिकादित्यस्य असम्बन्धः तच्च तस्याम् अवस्थायाम् एकनिमिषं तिष्ठतु अप्रातिपदिकत्वादित्येव योजनीयं प्रश्लेषः गतः कुतः पूर्वं ज्ञाप्रातिपदिकादिति न सम्बध्यते चेत् पुनः प्रातिपदिकत्वम् अस्ति चेत् कः सम्बन्धः एकः प्रश्लेषः स्थापनीयः नीचे ही लिखितं पश्यन्तु अलौकिकप्रक्रिया वाक्ये एव समासान्तप्रवृत्त्या तदानीं ज्ञावन्तत्व प्रातिपदिकत्वयोः असम्भवात् प्रातिपदिकत्वमेव न सम्भवति इति कृत्वा तत्र प्रश्लेषः एकः स्थापनीयः इत्यस्य तस्याम् अवस्थायां वाक्यस्य अप्रातिपदिकत्वात् प्रातिपदिकसंज्ञायां प्रयोजनमेव नास्ति तस्य प्रातिपदिकसंज्ञायां क्रियमाणायां प्रयोजनं ककारान्ते तु प्रातिपदिकसंज्ञायाः प्रयोजनमस्ति कुत्र बहु जस् गोमत् जस् का इत्यस्ति खलु तस्य तु प्रातिपदिकसंज्ञा अस्ति तद्धितान्तत्वात् प्रातिपदिकसंज्ञा अस्ति कस्य प्रातिपदिकसंज्ञा नोच्यते बहु जस् गोमत् इत्यस्य समासस्य यस्य समासत्वम् अपेक्षते तस्य वा बहु जस् गोमत् का इत्यस्य वा इदानीं समासत्वं तस्य प्रातिपदिकत्वं तद्धितान्तत्वप्रयुक्तप्रातिपदिकत्ववशादेव कार्यं सम्पन्नं खलु पुनः इदानीं प्रातिपदिकसंज्ञां कृत्वा किं कर्तव्यं पूर्वोक्तप्रातिपदिकसंज्ञयोः यत् कर्तव्यं विशिष्टात् सुबुत्पत्तिः तद्धितान्तत्वादेव प्रातिपदिकसंज्ञा अस्ति इति कृत्वा पूर्वं कार्यं न कृतं खलु इदानीं क्रियते पुनः समासत्वप्रयुक्तं समाससंज्ञां कृत्वा समासप्रयुक्तप्रातिपदिकसंज्ञायाः संज्ञायाः किं फलं किमपि फलं नास्ति इति कृत्वा तन्न क्रियते इत्युक्तम् पुनस्तुपि च अकृते प्रत्ययलक्षणेन सुबन्तत्वात् समाससंज्ञा कपः तद्वाक्यावयवत्वेन तद्ग्रहणेन तदन्तस्य ग्रहणम् इदमेव मया आरम्भप्रभृति उच्यते कपः किं वदति प्रत्ययलक्षणेन इदानीं किं पृच्छति बहु जस् गोमत् जस् अथवा बहु जस् चर्मन् जस् इति वर्तते सुब्लुक् जातं चेत् लुक् खलु लुकि सति समाससं पूर्वं तु समाससंज्ञा न कृता पूर्वं तद्धितान्तः तद्धितान्तत्वात् सुब्लुक् कृतं समासत्वात् सुब्लुक् न कृतं तद्धितान्तत्वात् सुब्लुक् कृते समाससंज्ञा अनन्तरं क्रियते विशिष्टात् सुबुत्पत्तेः प्रागेव समाससंज्ञा क्रियते समाससंज्ञा तु सुबन्तयोः सुबन्तं नास्ति लुका प्रत्ययस्तु लुका लुप्तः इति कृत्वा सुबन्तत्वज्ञानं नास्ति खलु इत्युक्तौ प्रत्ययलक्षणं क्रियते इति वदति प्रत्ययलक्षणेन मम पदत्वबुद्धिरस्ति इति कृत्वा समाससंज्ञा क्रियते इति वदति तथा एतावत् सुलभम् अंशं शब्दरत्नकारः स्पृशति वा अत्र प्रत्ययलक्षणं कर्तुं न शक्यते इति एकः क्लेशः आगतः कुतः उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इति बहु जस् चर्मन् जस् इत्यत्र विभक्तिलुगनन्तरं बहुशब्दस्य पदत्वबुद्धिरायाति चर्मन् इत्यस्य वा अथवा गोमत् शब्दस्य पदत्वबुद्धिर्नायाति उत्तरपदत्वे च अपदादिविधौ प्रत्ययलक्षणप्रतिषेधः प्रत्ययलक्षणस्य प्रतिषेधो वर्तते अतः पदादिविधिः कोऽपि नास्ति इति कृत्वा प्रत्ययलक्षणं किं प्रत्ययलक्षणं नास्ति चेत् पदत्वबुद्धिर्नास्ति चेत् समाससंज्ञा वा कथं कर्तुं शक्यते इति पृच्छति कपः अतः ततः प्राक् कपः तद्वाक्यावयवत्वेन तद्ग्रहणेन तदन्तस्य ग्रहणं सुपि च कृते इति तद्ग्रहणेन ग्रहणं कप इदानीं कप्रत्ययः यः कृतः सः कप्रत्ययः पूर्वोक्तमनुसन्धेयं तद्विशिष्टस्य प्रातिपदिकसंज्ञां समाससंज्ञां स्वीकुर्वन्तु तद्रहितस्य प्रातिपदिकसंज्ञां स्वीकुर्वन्तु भवदिच्छा यदि तद्विशिष्टस्य प्रातिपदिकसंज्ञा इत्युच्यते क्षम्यतां समाससंज्ञा तादृश समासान्तविशिष्टस्य समाससंज्ञा इत्युच्यतां तद्रहितस्य वा उच्यतां तद्विशिष्टस्य उच्यते चेत् कथम् अयं समासो भवति इत्युक्तौ कपः तद्वाक्यावयवत्वेन तद्ग्रहणेन ग्रहणं तस्य समासग्रहणेन सोऽपि गृह्यते समासान्तप्रत्ययोऽपि गृह्यते अनेन किं सूचयति भवदिच्छामित्येव सूचयति तद्विशिष्टस्य समाससंज्ञां करोति चेत् साक्षात् समासत्वमस्ति तद्विशिष्टस्य समाससंज्ञा न क्रियते परन्तु तद्वाक्यस्यैव अवयवः इति कृत्वा
तद्वाक्यस्य अवयवत्वेन समासग्रहणेन तद्गृह्यते इत्यर्थः। हस्ते व्रणं जातं चेत् देवदत्ता आगच्छ इत्युक्तौ व्रणसहितः आगच्छति वा व्रणरहितः आगच्छति वा? अवयवग्रहणे तदवयवस्यापि ग्रहणम् अस्ति एव इत्यभिप्रायेण तस्यापि ग्रहणं सिद्ध्यति। अत्र समासः एव न प्राप्तः तर्हि कथम्? अत्र प्रत्ययलक्षणं कर्तुं न शक्नुमः। तद् अग्रिमप्रश्नः। तदेव ग्रन्थकारे इदानीं तत् सिद्धमत्कृत्य कप्रत्ययः भवति, तदानीम् अयं प्रश्नः उदेति। सा परिभाषा किमासीत्? उत्तरपदे उत्तरपदत्वे चापदादिविधौ प्रतिषेधः। सुपिच कृते इति क्वाचित् कः पाठः प्रामादिकः। यद्यपि तत्र पाठे अलौकिकविग्रहवाक्येऽपि अन्यपदार्थान्तर्भावेण एकार्थी भावात् स्त्रीत्वसत्त्वेन पूर्वण्टापि ततः सुपि आपः परत्वात् भावात् बहुजन्मिका इत्यत्र सिद्धिरस्ति, तथापि तदुत्पत्तिपर्यन्तं समाससंज्ञायाः अप्रवृत्तौ मानाभावात्। इदानीं तदर्थं बहुजन्मिका इति न सिद्ध्यति इति खलु भवतां क्लेशः। बहुजन्मिका इति रूपसिद्ध्यर्थम् अहम् एकम् उपायं वदामि। भवन्तः किं कृतवन्तः? बहु जस् चर्मन् जस् का इत्यत्र तद्धितान्तत्वात् प्रातिपदिकसंज्ञां कृत्वा प्रातिपदिकसंज्ञायाः प्रयोजनद्वयम् अस्ति चेदपि एकमेव प्रयोजनं कृतवन्तः। किं तद् सुप्लुग् रूपं विशिष्टात् सुपत्पत्तिं न कृतवन्तः। एकं कार्यं विशिष्टात् प्रथमं समाससंज्ञातः प्रागेव पूर्वं किं कुर्वन्तु? तद्धितान्तत्वात् या प्रातिपदिकसंज्ञा वर्तते तादृशीं प्रातिपदिकसंज्ञामाश्रित्य विशिष्टात् सुप्रत्ययं कुर्वन्तु। स्त्रीप्रत्ययात् प्रागेव तदेव बहु तद् किं जातं? बहु जस् चर्मन् जस् का सु इति वर्तते। विशिष्टात् सुबुत्पत्तिः नाम सुब्लुक् मध्ये गुलुक् एवं विशिष्टात् सुबुत् अस्ति। तत् स्वीकृत्य तथा किं भवति? तदा अलौकिकप्रक्रियावाक्ये एव इदानीम् अन्यपदार्थ सुब आगतः इति कृत्वा अन्यपदार्थान्तर्भावेन एकार्थी भावोऽपि आरोपितः। विशिष्टात् सुप्रत्ययः कदा कर्तुं शक्यते? अन्यपदार्थज्ञानोत्तरमेव। विशिष्टात् एकवचनं कर्तव्यं वा द्विवचनं कर्तव्यं वा बहुवचनं कर्तव्यम् इति अन्यपदार्थज्ञानोत्तरमेव। सुपि च कृते इत्यस्य कः अर्थः? अन्यपदार्थोऽपि आलोचितः, सोऽपि अन्यपदार्थान्तर्भावेन अलौकिके विग्रहवाक्ये एव स्त्रीत्वमपि आरोपितम्। अन्यपदार्थः स्त्रीत्वं, सः एकार्थी भावे एव प्रविष्टः। अतः स्त्रीत्वान्तर्भावेन एकार्थी भावः अलौकिके विग्रहवाक्ये एव आरोपितः। अतः किं क्रियते? अलौकिके विग्रहवाक्ये एव एकार्थी भावः स्त्रीत्वान्तर्भावेण कृतः इति कृत्वा पूर्वं टाप् प्रत्ययः ततः सुपि आपः सुपः परत्वाभावात् एकार्थी भावेन किम् उच्यते? स्त्रीत्वविशिष्टः अर्थः उच्यते। तत् कुत्र आरोपितम्? बहु जस् चर्मन् जस् का इति खलु अलौकिकं विग्रहवाक्यं किं स्वीकृतम् अस्माभिः? बहु जस् चर्मन् जस् इति अलौकिकं विग्रहवाक्यम्। अत्रैव मया एकार्थी भावः आरोपितः। एकार्थी भावम् आरोप्य तत्रैव स्त्रीत्वमस्ति इत्यपि उक्तं। स्त्रीत्वमस्ति चेत् इदानीं स्त्रीत्वभानम् इदानीम् अग्रे स्वयं ग्रन्थकारः अग्रे वक्ष्यति। स्त्रीत्वकार्यं पूर्वं कर्तव्यं वा लिङ्गसंख्या विभक्तिकार्यं पूर्वं कर्तव्यं वा इत्युक्तौ स्त्रीत्वकार्यमेव पूर्वं कर्तव्यं। कुतः? सुप्रत्ययस्य उत्पत्त्यर्थं कारकान्वयः अपेक्षते। कारकभानं संख्याभानं प्रकृत्यर्थगत संख्या प्रकृत्यर्थगत कारकत्वं क्रियया अवगम्यते इति कृत्वा तद् क्रियापेक्षायां सत्यामेव तत् सुबुत्पत्तिः। परन्तु लिङ्गार्थं तु द्रव्यमस्ति चेत् पर्याप्तं, तत्र क्रियाभानं नापेक्षते इति कृत्वा अन्तरं गत्वा पूर्वं किं भवति? टाप् प्रत्ययः भवति, अनन्तरं सुप्रत्ययः। इदानीं समाससंज्ञापि न कृता। पश्यन्तु, पूर्वं किं कृतं? प्रातिपदिकसंज्ञा तद्धितान्तत्वात् प्रातिपदिकसंज्ञा विशिष्ट। इदानीम् एकार्थी भावारोपः एकार्थी कुतः? तद्धितार्थमपि एकार्थी भावः अपेक्षते खलु, सोऽपि वृत्तिरेव खलु। तादृशीम् एकार्थी भावं स्वीकृत्यापि कार्यं चलति। अथवा समासार्थं यः एकार्थी भावः सोऽपि आरोप्यताम्। आरोप्य तत्र स्त्रीत्वं कृत्वा भवद्भिः किञ्चित् कालं प्रतीक्षा कृता, पुनः सुपि च कृते, तद् इतोपि एकं प्रतीक्षां कृत्वा टाप् कृत्वा सुप् क्रियताम्, अनन्तरं समाससंज्ञां क्रियताम्। तर्हि बहुचर्मिका इत्यत्र तु आप् सुपः परो नास्ति इति वक्तुं न शक्यते खलु इति मध्ये कश्चित् अयं पैत्यविशिष्टः एव। मध्ये अस्मिन् प्रश्ने तथा बलं नास्ति, तदा समाधेन न अवगम्यते। सम्यगेव अस्ति, बहुचर्मिका इति सिद्ध्यति,
परन्तु त्रैवक्लेशः आरम्भप्रवृत्ति शब्दरत्नकारः तदेव वदति किमर्थं भोः प्रति इदानीं बहु जस् चर्मन् जस् इति वर्तते तप्रत्ययश्च अनन्तरं कृतः समीचीनम् एता तदा स्त्रीप्रत्ययः यदा उत्पद्यते ततः परं यदा ता प्रत्ययः सुप्रत्ययः तावत्पर्यन्तं समाससंज्ञा न भवति इत्यत्र किं प्रमाणम् समासार्थं तु सुबन्तद्वयमस्ति चेत् एकार्थी भावः अस्ति चेत् पर्याप्तं तत्र बहु जस् गों चर्मन् जस् इति वर्तते एव तस्याम् अवस्थायामेव प्रातिपदिकसंज्ञा क्रियते भवद्भिः आरम्भप्रवृत्ति किम् उच्यते बहु जस् चर्मन् जस् गा परन्तु तद्धितान्तत्वादेव प्रातिपदिकसंज्ञा क्रियते अनन्तरं मया तद्धितान्तत्वात् सुब्लुक् क्रियते समाससंज्ञा तु न क्रियते विशिष्टाद् विभक्तिः न क्रियते किमर्थं समाससंज्ञा तिष्ठति समासार्थं मम मम समासप्रवृत्त्यर्थं कः हेतुः सुबन्तद्वयम् अपेक्षते एकार्थी भावस्य अपेक्षते तत् पूर्वमेव अस्ति चेत् कप्रत्ययं किमर्थम् अपेक्षते स्त्रीप्रत्ययं किमर्थम् अपेक्षते सुबन्तं विशिष्टात् सुबुत्पत्तिः सर्वं यावत् भवन्तः किं वदन्ति विशिष्टात् सुबुत्पत्तिः यदा भवति विशिष्टात् यदा स्त्रीभानं भवति तदा एव समासार्थम् इदं सर्वं नैव अपेक्षते चेत् इदं केवलं समासः तदर्थं स्त्रीप्रत्ययार्थं समासः समाससंज्ञा इत्यर्थः समाससंज्ञा स्त्रीप्रत्ययार्थं समाससंज्ञा संख्यार्थं प्रतीक्षां यदि कुर्यात् अपेक्षा अस्ति चेत् भवत्युक्तं समीचीनं परन्तु समाससंज्ञायाः तत्र स्त्रीत्वस्य वा तत्र संख्यायाः वा अपेक्षा एव नास्ति ततः प्रागपि भवति अर्हति इति कृत्वा इयं केवलं कल्पनैव इदं प्रमाणसिद्धं नास्ति इति वदति परन्तु विषयः कठिनः परन्तु अवगम्यते चेत् स्वारस्यकः अवगतं वा अवगम्यते वा पुनः आगच्छतु भवान् एके वदतु किं नावगतमिति वदतु अत्र आगत्य दर्शय एतावत्पर्यन्तं मया अवगतं पश्चात् तद्धितान्तत्वात् अस्य प्रातिपदिकसंज्ञा कृता तेन बहुचर्मिका इत्यत्र इत्थं न सिद्ध्यति इति आपादनं कृतं तत् साधनार्थम् एकः उपायः उक्तः किं क्रियते साधनार्थं बहुचर्मिका इति किमर्थं न सिद्ध्यति तत्र सुपः परः तद् वारयामि सुपः परत्वं वार्यते चेत् चर्मिका इति सिद्ध्यति खलु सुपः परत्वं वार्यते सुप् पूर्वं नास्ति चेत् सुप् अनन्तरमेव अस्ति चेत् टाप् पूर्वं भवति अनन्तरं सुप् प्रत्ययो भवति चेत् सुपः परत्वं नायाति मध्ये इदानीं किं जातं पूर्वं सुप् विशिष्टात् सुप् अनन्तरं टाप् प्रत्ययः इति मया किं क्रियते पूर्वं टाप् प्रत्ययः क्रियते पूर्वं टाप् प्रत्ययः कथं क्रियते विशिष्टं कार्यं जातं विशिष्टस्य तद्धितान्तत्वात् समाससंज्ञा न क्रियते कस्य बहु जस् चर्मन् जस् का अस्य किं न कृतं मया संज्ञा न कृता तत् किं तद्धितान्तमेव तद्धितान्तत्वात् किं भवति प्रातिपदिकसंज्ञायां सत्यां किं भवति सुब्लुक् भवति प्रातिपदिकसंज्ञायां द्वितीयं कार्यं किं भवति विशिष्टात् सुबुत्पत्तिः तस्यैव खलु प्रातिपदिकसंज्ञायाः एव खलु प्रयोजनं परन्तु विशिष्टा मया सुप्रत्ययः न क्रियते किं करोमि इदानीं तद्धितान्तत्वात् प्रातिपदिकसंज्ञां करोमि प्रातिपदिकसंज्ञां कृत्वा सुब्लुक् करोमि परन्तु समाससंज्ञामपि न करोमि कृत्वा किं करोमि अत्र एकार्थी भावम् आरोपयामि आरोप्य एकार्थी भावे एव स्त्रीत्वमपि अन्तर्भूतम् अन्यपदार्थोऽपि तत्रैव खलु भाति अन्यपदार्थे स्त्रीत्वभानमस्ति यदि समासः क्रियते तर्हि अन्यपदार्थस्य भानं भवति समासात् प्रागेव खलु एकार्थी भावः आरोपणीयः एकार्थी भावे सति एकार्थी भावेन समासः प्रतीयते अलौकिके तदर्थं मया उक्तम् एतदर्थं समासं वा स्वीकरोतु कप्रत्ययेन यः कप्रत्ययोऽपि तद्धितप्रत्ययः तत्रापि वृत्तिः तत्रापि एकार्थी भावः अपेक्षते सः एकार्थी भावः एव स्त्रीत्वान्तर्भूतः तस्मिन् एकार्थी नाम पिण्डीभूतः तस्मिन्नेव अर्थे स्त्रीत्वभानमपि अस्ति इति कृत्वा मया किं क्रियते विशिष्टात् तादृश एकार्थी भावं स्वीकृत्य एव टाप् प्रत्ययः क्रियते विशिष्टात् सुप्रत्ययोऽपि न क्रियते अत्र यदि तद्धितान्तत्वात् भवति तर्हि समासः भवति चेत् अन्यपदार्थस्य अपेक्षा भवति तर्हि अत्र स्त्रीत्वं प्रतिभाति परञ्च यदा तद्धितवृत्तिः क्रियते तदा
स्त्रीत्वम् अत्र स्त्रीत्वस्य समासो नापेक्षते भो, सम्यक् शृणोतु। एकार्थी भावः अपेक्षते। एकार्थी भावः एकार्थी भावे सति समासो भवति इति नियमः। तत् विषयान्तरे वक्ष्यामि। प्रथमम् एवं चिन्तयतु, सिद्धवत्कृत्य वचतु। अलौकिके विग्रहवाक्ये एव भवता एकार्थी भावः आरोपणीयः। तत् समासप्रयुक्तं वा आरोपया, तद्धितान्तत्वप्रयुक्तं वा आरोपया, मम तत्र विप्रतिपत्तिर्नास्ति। सौकर्यानुसारं समासप्रयुक्तमेव इति चिन्तया आरोपितं। परन्तु मया समाससंज्ञा च न कृता, केवलम् एकार्थी भावः एव आरोपितः। तस्य आलोचना तथैव। तत् योग्यं वा अयोग्यं वा इदानीं पश्यामः। मया समाससंज्ञा न कृता, समासार्थम् एकार्थी भावः। समास एव एकार्थी भावो नास्ति खलु। समासः अन्यः, एकार्थी भावः अन्यः। मया किं कृतम्? एकार्थी भावः कृतः। एकार्थी भावेव स्त्रीत्वमपि अस्ति, एकार्थी भावेव अन्यपदार्थोऽपि अस्ति। तत् स्वीकृत्य मया किं कृतं? प्रथमं टाप् प्रत्ययः कृतः, अनन्तरं सुप्रत्ययः कृतः। इदानीं सुपः परो वा असुपः परो वा? सुपः परो न, प्रथमं टाप् प्रत्ययः अनन्तरं सुप्रत्ययः। इदानीं समाससंज्ञां करोतु इति वदति। नाम प्रथमम् एकार्थी भावस्य आरोपः, एकार्थी भावस्य आरोपनन्तरं तद्गतस्त्रीत्वं स्वीकृत्य टाप् प्रत्ययः, अनन्तरं विशिष्टात् सुप्रत्ययः, अनन्तरं समाससंज्ञा इति वदति। इदानीम् इति चेत् बहुचर्मिका इति सिद्ध्यति खलु इति पृष्टं। तदा वदति इदानीं यदा बहुचर्मिका इत्यत्र अलौकिके विग्रहवाक्ये एकार्थी भावः आरोपितः, आरोपानन्तरं सः किमर्थं तूष्णीं तिष्ठति समाससंज्ञां विना? अवगतं वा? एकार्थी भावः आरोपितः, आरोपिते एकार्थी भावश्च क्रियते, समाससंज्ञा च न क्रियते इति वदति। किमर्थं समाससंज्ञा न? एकार्थी भावश्चेत् समाससंज्ञां कृत्वा एकार्थी भावान्तर्गत स्त्रीत्वं निमित्तीकृत्य टाप् प्रत्ययः अनन्तरं सुप्रत्ययः इति भवता उच्यते। मया तत्र किं सिद्धान्तिना किं पृष्टम्? एकार्थी भावः यदा आरोपितः, एकार्थी भाव आरोपानन्तरं समाससंज्ञा किमर्थं न भवति? समाससंज्ञार्थं तु स्त्रीप्रत्ययस्य अपेक्षा अस्ति वा? अस्ति वा? समाससंज्ञार्थं तु स्त्रीप्रत्ययस्य अपेक्षा अस्ति वा? नास्ति। अस्तु, विभक्तिप्रत्यय विशिष्टाद् विभक्तिप्रत्ययस्य अपेक्षा अस्ति वा? नापेक्षते। भो एकार्थी भावः अस्ति चेत् समाससंज्ञा भवत्येव खलु। इति कृत्वा विशिष्टाद् यः विभक्तिः, विशिष्टाद् यः स्त्रीप्रत्ययः, तदुत्पत्तिपर्यन्तं समाससंज्ञा न भवति इति को हेतुः इति पृच्छति। अवगतं वा? किम् अवगतम्? अत्र इदं पर्याप्तम्। इदानीम् आलोच्य मध्याह्ने वदतु। अवगतं खलु? भेदः पूर्वं सः किं चिन्तयति? अत्र एकार्थी भावम् आरोपयति, एकार्थी भावम् आरोप्य एकार्थी भावप्रयुक्त समाससंज्ञां न करोमि। किं करोमि? विशिष्टात् एकार्थी भावान्तर्गत स्त्रीत्वं निमित्तीकृत्य टाप् प्रत्ययं करोमि, अनन्तरं सुप्रत्ययं करोमि, अनन्तरं समाससंज्ञां करोमि इति वदति। मध्ये स्टेप् द्वयं यत् त्यक्तं तदर्थं परन्तु मध्ये यदा भवता यावता स्त्रीप्रत्ययः क्रियते, यावता सुप्रत्ययः क्रियते, तावत्पर्यन्तं समाससंज्ञा न भवति इत्यत्र हेतुर्नास्ति। एकार्थी भावः अस्ति चेत् समाससंज्ञा भवति। समाससंज्ञा भवति चेत् ततः पूर्वमेव टाप् प्रत्ययः इति कर्तुं न शक्यते। समास तदेव वदति, तदुत्पत्तिपर्यन्तं समाससंज्ञायाः अप्रवृत्तौ मानाभावात् न च सुबन्तत्वाभावः। अनेन सुपा समुदायस्य सुबन्तत्वेपि उत्तरपदमात्रस्य तत्त्वाभावात्। उपविशतु। न च सुबन्तत्वाभावः अनेन सुप समुदायस्य सुबन्तत्वेपि उत्तरपदमात्रस्य तत्त्वाभावात्। अयं किं चिन्तयति? बहुजस् मया उक्तं खलु, उत्तरपदत्वे चापदादिविधौ प्रतिषेधः। समाससंज्ञार्थं तु किम् अपेक्षते? सः इदानीं सोऽपि बुद्धिमान्, पुनः बुद्धिमान् पृच्छति। भवता मया किं पृष्टं? बहुजस् गोमत्त जस् इत्यस्याम् अवस्थायां समाससंज्ञा एकार्थी भावः आरोप्यते, आरोपितेपि एकार्थी भावे समाससंज्ञा न क्रियते, स्त्रीत्वप्रयुक्तं कार्यं क्रियते, विभक्तिश्च क्रियते। इत्युक्तौ सिद्धान्तिना किं पृष्टं? भो तावत्पर्यन्तं समाससंज्ञा किमर्थं न भवति इति पृष्टं। तदा वदति समाससंज्ञया प्रतीक्षा कर्तव्यैव। कुतः? सुबन्तयोः खलु समासः। यावत्पर्यन्तं विशिष्टात् सुबुत्पत्तिः न भवति तस्य सुबन्तत्वं नायाति इति कृत्वा तथा सुबुत्पत्तिः समाससंज्ञा एव सुबुत्पत्तिम् अपेक्षते इति कश्चित् ब्रूयात्। तं प्रति ब्रूयात्, भोः विशिष्टात् सुबुत्पत्तिः इत्यस्य द्वितीयं पदं सुबन्तं भवति इत्यर्थो वा? नास्ति खलु।
विशिष्टात् सुबुत्पत्तिः इत्यस्य द्वितीयं पदं सुबन्तं भवति इति अर्थो नास्ति खलु। अतः विशिष्टात् सुबुत्पत्तिर्भवति चेदपि तत् उत्तरपदं द्वितीयपदम् अपदमेव प्रत्ययलक्षणेन। अतः अस्मिन् पक्षे उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इति प्रत्ययलक्षणं नायाति इति। वस्तुतः उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इत्यस्य विषयः अत्र नास्ति। यत्र उत्तरपदस्य कार्यत्वं तत्रैव इति एकः इति उत्तरपदस्य कार्यत्वं तत्रैव इति दीक्षितरीत्या उत्तरपदस्य यत्र पदत्वप्रयुक्तं कार्यं भवति तत्रैव इति। अतः उभयमपि अत्र नास्ति इति कृत्वा अत्र उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इति प्रतिषेधः नैव आयाति इति कृत्वा प्रत्ययलक्षणेन उभयोः पदत्वबुद्धिरस्ति इति कृत्वा अवश्यं यदा एकार्थी भावः आरोपितः तदा एव झटिति समाससंज्ञा भवति। समाससंज्ञायां सत्यां कप् प्रत्ययो भवति। कप् प्रत्ययः एतदवयवः इति अवगन्तुं शक्यते। इदानीं भवतेव पृष्टं पूर्वं कप् प्रत्ययो वा अनन्तरं कप् प्रत्ययो वा यस्याम् अवस्थायाम् अस्माकं क्लेशः। अतः सः वस्तुतस्तु तद्धितान्तत्वनिमित्तप्रातिपदिकसंज्ञा समकालमेव विरोधाभावेन तत्पूर्वभागस्य समाससंज्ञा इति बोध्यं सिद्धान्तः। एतावत्पर्यन्तं कृत्वा चिन्ता इति विषयः कः। इदानीं अयमेव मुख्यांशः। बहु जस् चर्मन् जस् का इति खलु। इदानीं प्रथमम् अस्माभिः किं कृतं, पूर्वं तद्धितसंज्ञा, अनन्तरं तद्धितान्तत्वात् प्रातिपदिकसंज्ञा, अनन्तरं सुब्लुक्, पुनः अनन्तरं समाससंज्ञा। इदं सर्वं किमर्थं, समाससंज्ञा तद्धितान्तत्वात् प्रातिपदिकसंज्ञा, तद्धितसंज्ञा, समाससंज्ञा विरोधाभावात् यद्यपि कप् प्रत्ययान्तस्य समाससंज्ञा मास्तु, बहु जस् चर्मन् जस् का इत्यस्य यस्मिन् काले यत्कालावच्छेदेन भवता तद्धितसंज्ञा क्रियते तत्कालावच्छेदेनैव बहु जस् चर्मन् जस् इत्यस्य मया समाससंज्ञापि क्रियते। तद् एकस्मिन्नेव क्षणे प्रक्रियापि नास्ति। प्रथमक्षणे तद्धितः, द्वितीयक्षणे समासो न, प्रथमक्षणे एव यस्मिन् क्षणे भवता कप्रत्ययान्तस्य तद्धितसंज्ञां कृत्वा तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञा क्रियते तस्मिन्नेव क्षणे विरोधो नास्ति इति कृत्वा बहु जस् चर्मन् जस् इत्यस्य प्रातिपदिकसंज्ञा सिद्ध्यति, समाससंज्ञा सिद्ध्यति। अतः तस्य विशिष्टस्यापि प्रातिपदिकत्वमस्ति। इदानीं प्रातिपदिकत्वमस्ति वा न वा इति अग्रे चिन्ता। विशिष्टस्य प्रातिपदिकत्वमस्ति चेत् सौकर्यं, विशिष्टात् सुबुत्पत्तिः। तदवयवस्य प्रातिपदिकत्वमस्ति चेत् ततः सुबुत्पत्तिः। परन्तु तद् नापेक्षते। कुतः, पूर्वमेव उक्तं समासान्तविषये प्रातिपदिकसंज्ञायाः ज्ञाप्रातिपदिकादित्यस्य अधिकारो नापेक्षते। कप् प्रत्ययस्य उत्पत्त्यर्थं तस्य प्रातिपदिकसंज्ञा नापेक्षते, परन्तु समाससंज्ञा तु भवति। यत्र यत्र समाससंज्ञा तत्र सर्वत्रापि प्रातिपदिकसंज्ञया भाव्यमिति कोऽपि निर्बन्धो नास्ति। समासस्य प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञायाः प्रयोजनं नास्ति इति कृत्वा समाससंज्ञायां सत्यामपि तद्विशिष्ट बहु जस् गोमत् जस् इत्यस्य मया समाससंज्ञा क्रियते, प्रातिपदिकसंज्ञा न क्रियते। प्रातिपदिकसंज्ञा कस्य क्रियते, बहु जस् गोमत् जस् का इत्यस्यैव क्रियते, तेनैव सर्वं कार्यं निष्पद्यते इति कृत्वा यत्कालावच्छेदेन कप् प्रत्ययान्ते प्रातिपदिकसंज्ञा तत्कालावच्छेदेनैव पूर्वभागस्य मया समाससंज्ञा क्रियते इति कृत्वा अत्र पूर्वं किम् उत्पद्यते अनन्तरं किम् उत्पद्यते इति विरोधे एव नास्ति। अतः उत्तरपदस्य अवयवः इति उत्तरपदं सुपः प्राक् सुपः परः इति पक्षे एव स्वारस्यं वर्तते इति विचारम् उपस्थापयति। तर्हि समासान्तः समासस्य अवयवः भवति वा? भवतु। समासस्य अवयवः खलु, यदि तदेव खलु समासः। इदानीं समाससंज्ञा भवन्तः तत्तु प्रश्नान्तरं किं बहु जस् गोमत् जस् का इत्यस्य यदा तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञा क्रियते तस्मिन्नेव काले भवन्तः ककार विशिष्टस्य वा प्रातिपदिकसंज्ञां कुर्वन्तु, समाससंज्ञां कुर्वन्तु। यदि तस्मिन् काले कप्रत्ययस्य समाससंज्ञा तद्विशिष्टस्य प्रातिपदिकसंज्ञायां प्रयोजनं नास्ति इति चिन्त्यते तद् पूर्वभागस्य वा समाससंज्ञां कुर्वन्तु। उभयथापि अस्माकं क्षतिर्नास्ति। कुतः, तद् यदि तत् तत् कप्रत्ययम् उक्त्वा पूर्वभागस्य समाससंज्ञा क्रियते चेत् समासान्तः द्वन्द्वान्ते श्रूयमाणवदिति योजयामि। विशिष्टस्य प्रातिपदिकसंज्ञा क्रियते, विशिष्टस्य समाससंज्ञा क्रियते चेत् साक्षात् समासान्तावयवः इति। विरोधः कुत्र, क्रमिकत्वं यदा कल्पितं तदा एव विरोधः।
यदा प्रातिपदिक विशिष्ट तद्धितान्तत्व प्रयुक्त प्रातिपदिक संज्ञा भवति तस्मिन्नेव काले पूर्वभागस्य समाससंज्ञा भवति। पूर्वभागस्य इति कथनेन जनेन कब्रहितस्य इति ग्रन्थकारः चिन्तयति इति भाति। कुतः स्वयं पूर्वमपि एकं वाक्यम् उच्यते कपः तद्वाक्यावयवत्वेन तद्ग्रहणेन ग्रहणम् इति वदति। नाम समासग्रहणेन ग्रहणम् इति वदति। यदि कप् विशिष्टस्यापि समासत्वम् अस्ति चेत् तद्ग्रहणेन ग्रहणं तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति कदा तद् अस्य अग्रहणे प्रसक्ते खलु तद्ग्रहणेन ग्रहणम् इति वक्तव्यम्। यदि तद्विशिष्टस्यैव समासत्वम् अस्ति चेत् तदवयव तद्ग्रहणेन तदवयवस्यापि ग्रहणम् इत्यस्य को अभिप्रायः तथा स्वारस्यं नास्ति। अतः तद्ग्रहितस्य पूर्वभागस्यैव इति स्वारस्यं भाति। परन्तु व्याख्यातारः वदन्ति अत्र उभयथापि ग्रन्थः योजयितुं शक्यते चेत् तत्र कागदन्तपरीक्षा न कर्तव्या। परन्तु विषयस्तु किञ्चित् कन्फ्यूस् जनयति। विषयस्तु एतावानेव मूलग्रन्थमेव समर्थयति। एकः अंशः मूलोक्तापेक्षया अन्ततो गत्वा शब्दरत्नकाले इदं ज्ञातव्यं कुत्र अनयो एतावता ग्रन्थेन कुत्र अनयोः वैमत्यम् आगतम् इत्युक्तौ ज्ञाप्रातिपदिका समासान्तेषु ज्ञाप्रातिपदिकादित्यस्य सम्बन्धो वक्तव्यः इति मनोरमाकारस्य पक्षः आसीत्। सः वारितः। कुतः सुबन्तात् तद्धितोत्पत्तिर्नास्ति। एवं व्यवस्थां क्रियमाणायाम् इदानीं सुबन्तात् तद्धितोत्पत्तिः इति नियमानुसारेण खलु भवता अग्रे मनोरमाकारेणैव उक्तं ज्ञापग्रहणं मास्तु। ततः वस्तुतस्तु इति पक्षं स्वीकृत्य सुबन्तात् तद्धितोत्पत्तिरस्ति इति कृत्वा पूर्वं नीप् स्त्रीप्रत्यये एव उत्पद्यते अनन्तरमेव तद्धितप्रत्ययः इति। परन्तु तमंशम् अयं वारयति। तर्हि नागेशमते ज्ञापकम् अपेक्षते इति जातं। ज्ञापकतः यदा अत्यन्तस्वार्थिके एव प्रत्ययः उत्पद्यते चेत् अस्माकं तु पुनः बहुगोमतीका इत्यत्र पुनः क्लेशः एव। अत्यन्तस्वार्थिकेषु भवतां तद्धितप्रत्ययः एव पूर्वम् उत्पद्यते अनन्तरं स्त्रीप्रत्ययः उत्पद्यते इति वक्तव्यं खलु। तर्हि बहुगोमतिकः आर्यका इत्यत्र ज्ञापके सति पूर्वं तद्धित स्त्रीप्रत्ययः अनन्तरं तद्धितप्रत्ययः इति आर्यिका इत्यत्र उक्तं। परन्तु भवन्तः अत्यन्तस्वार्थिकविषये अयं नियमः न प्रवर्तते इत्युच्यते चेत् आर्यका इत्यत्रापि अत्यन्तस्वार्थिके एव प्रत्ययः अत्यन्तस्वार्थिके अयं नियमः न प्रवर्तते। नियमो न प्रवर्तते इति किं कः यः अन्तरङ्गः सः पूर्वं प्रवर्तेत चेत् केन रूपद्वयमस्ति इति केन उक्तम् इति पृच्छति। मनोरमाकारेण खलु उक्तम् आर्यका इति। तत्र यदि कुतः नसामि वचने ह्यापि भवद्भिः पृष्टं खलु नसामि वचने इत्यत्र ज्ञापयिष्यमाण कना इति तत्र ज्ञापकं भाष्यकारेण नोक्तं मनोरमाकारेण उच्यते। इति कृत्वा आर्यशब्दात् कन् प्रत्ययो भवति इत्यत्रैव प्रमाणं नास्ति। यद्यभिधानमस्ति तर्हि एकं रूप्यं भवति चेत् आर्यिका इत्येव रूपं भवति। तत्र आर्यिका आर्यका इति रूपद्वयं न भवति इति कृत्वा नियमेन भवता किं कृतं सुबन्तात् ज्ञाभ्यां प्राङ् मा भूत् यन्तात् तद्धितोत्पत्तिः यथा स्यात् ज्ञाभ्यां प्राङ् मा भूत् इत्यस्य प्रयोजनं किम् उक्तम् आर्यिका आर्यका लोहिनिका लोहितिका इति रूपद्वयसिद्धिः। एतदभावे लोहिनिका इति न सिद्ध्यति। अन्तरङ्गत्वात् पूर्वं तद्धितप्रत्ययः स्यात् अनन्तरं स्त्रीप्रत्ययः स्यात् लोहितिका इत्येव स्यात् न तु लोहिनिका इति भवता उक्तम्। एतादृशज्ञापकसत्त्वे द्वयं भवति इति तदा परन्तु लोहिनिका इति सिद्ध्यर्थमेव लोहितान् मणौ इत्यस्मिन् सूत्रे एकं वार्तिकमस्ति। लोहितात् लिङ्गबाधनं च इति एकं वार्तिककारेण प्रणीतम्। अतः लोहितान् लिङ्गबाधनं वा इति अथवा लोहितान् लिङ्गबाधनं वा इत्येव लोहितान् लिङ्गबाधनं वा इति तेन वार्तिकेनैव अनेन ज्ञापकेन तत्र विकल्पः न कर्तव्यः। लोहितान् लिङ्गबाधनं वा इति वार्तिकसहकारेण तत्र लोहितशब्दस्य लिङ्गबाधनं कृत्वा लोहितशब्द वर्णादनुदात्तात्तोपधात्तो नः इति अकृत्वा लोहितिका इति रूपं लिङ्गबाधनं वा इत्यस्ति खलु। यदा लिङ्गबाधनं क्रियते तदा लोहितिका लिङ्गबाधनं न क्रियते लोहिनिका इति रूपद्वयं वचनादेव सिद्धं ज्ञापकान् न लोहितान् लिङ्गबाधनं वा इति तदर्थमेव वार्तिककारैः
लोहितालिङ्गबाधनं वा इति अतिरिक्तं वाक्यं प्रणीतम् इति कृत्वा अनेन ज्ञापनेन साधनीयं नास्ति इति समाधानम् उक्तम्। आर्यका आर्यिका इत्यत्र तु मम तु आर्यिका इत्येकमेव रूपम्। कुतः तत्र अन्तरङ्गत्वात् पूर्वं कप्रत्ययो भवति, कप्रत्यये सति टाप्रत्ययो भवति, टाप्रत्यये सति प्रत्ययस्थादित्यनेन त्वमेव भवति, एकमेव रूपं। तत्र वर्णादन उदीचामातस्थाने यकपूर्वायः इत्यस्य विषयतैव नास्ति। पूर्वमेव टाप्रत्ययः भवति चेत् आतस्थानिकः कालः लभ्यते। तदर्थम् आर्यिका आर्यका मम पक्षे आर्यका इति रूपमेव नास्ति। कुतः नास्ति इत्युक्तौ वस्तुतः आर्यका आर्यिका इति एकमपि रूपं नास्ति इत्यत्र मम एकरूपम् अस्ति न। कुतः भवता यद् वक्ष्यते नसामि वचने इत्यत्र कन् ज्ञाप्यते इत्युक्तं खलु, तद् भवता ज्ञापितं। ज्ञापनं मया न व्याख्यात्रा न कर्तव्यं, पतञ्जलिना महाभाष्यकारेण वक्तव्यं। महाभाष्यकारेण तु तादृशयोगविभागादिकं तु न कृतम् इति कृत्वा तत्र आर्यशब्दात् कन् प्रत्ययो भवति इत्यत्रैव प्रमाणं नास्ति इति कृत्वा आर्यकशब्द एव नास्ति। अतः आर्यकशब्दः अस्ति चेत् आर्यिका आर्यिका इति रूपं भवति वा इति विचारः कर्तव्यः। तादृशशब्द एव नास्ति इति चिन्त्यते चेत् ज्ञापनं नापेक्षते। ज्ञापकस्य एतादृशविशेषार्थोऽपि विशेषार्थोऽपि न कल्पनीयः इति सिद्ध्यति। लोहिनिका लोहितिका इति रूपम् अपेक्षते। तदर्थमेव वार्तिककाले वार्तिकान्तरं प्रणीतं। तदर्थं ज्ञापनं नापेक्षते। लोहिता लिङ्गबाधनं वा, यदा लोहितशब्दस्य लिङ्गबाधनं क्रियते तद् किं भवति? वर्णादनुदात्तात्तोधात्तो नः इति न प्रवर्तते। तर्हि किं सिद्ध्यति? लोहितिका इति सिद्ध्यति। वा इति कथनात् लिङ्गबाधनं विकल्पेन कर्तव्यं। लिङ्गं विवक्ष्यते चेत् वर्णादनुदात्तात्तोधात्तो नः इति सिद्ध्यति। लोहितिका इति सिद्ध्यति। लोहिनिका इति सिद्ध्यति। वार्तिकेनैव स्वारसिकेनैव सिद्धे। तदर्थं ज्ञाभ्यां प्राङ्मा भूत् इत्यर्थं यत् बहु प्रपञ्चः कृतः सः सर्वोऽपि व्यर्थ एव इति अत्र उपपादयति। इदं मध्याह्ने किञ्चित् अवशिष्टं तद् कृत्वधिकसमासाश्च इत्यत्र मध्ये मध्ये यत् शब्दरत्नग्रन्थः अवशिष्टः तन्मध्ये पश्यामः। कृत्वधिकसमासाश्च शब्दरत्नग्रन्थे एतावान् क्लेशो नास्ति। अत्र तैः उक्तं खलु, तैः किं कृतं? स्वकीयः अभिप्रायः शब्दरत्नग्रन्थः किमर्थं क्लिष्टः इत्युक्तौ स्वकीयः अभिप्रायः मूलकारेणैव वाचनीयः इति एकः अवगतं खलु। मूलवाक्यस्यापि मूलवाक्यं तुच्छमिति न वदन्ति, दुष्टमिति न वदन्ति। मूलवाक्यस्यापि अयमेव अभिप्रायः इति वाक्यानि योजयित्वा वदन्ति। तदा मूलकारस्यापि अयमेव अभिप्रायः इत्युच्यते चेत् अस्ति। इदं किमर्थं वदति? इदमेकम् उक्त्वा विरमामि। किमर्थं मूलकारस्य भवति मदीयः अभिप्रायः इति उच्यते चेत् पर्याप्तं खलु। मूलकारस्यापि अयमेव अभिप्रायः इति किमर्थं वक्तव्यम्? अस्माकम् एकः नियमः अस्ति, यथोत्तरं मुनीनां प्रामाण्यम्। तत् कथं सिद्धम् इत्युक्तौ यद्यपि एते मुनयः न सन्ति, व्याख्यातारः एव, परन्तु कुत्रापि एवं भवति वा? यथोत्तरं मुनीनां प्रामाण्यम् इति तु सूत्रकारेण एव उक्तम् इति नागेशः वक्ष्यति। परन्तु कश्चित् सूत्रकारः मम व्याख्याता अग्रे आगमिष्यति, सः व्याख्याता मां खण्डयिष्यति, तस्य खण्डनमेव युक्तम् इति कश्चित् वदति वा? खण्डनम् इत्यस्य सः न ज्ञातवान् इत्येव खलु वयं चिन्तयामः। तर्हि यथोत्तरं मुनीनां प्रामाण्यं कथं सिद्ध्यति? किञ्च इतरेषु शास्त्रेषु कुत्रापि इयं व्यवस्था नास्ति। सूत्रकारमतमेव प्रबलं। भाष्यापेक्षया वार्तिकं प्रबलं, वार्तिकापेक्षया सूत्रं प्रबलं। कुत्रापि एवं नास्ति। किञ्च पूर्वं प्रबलं नास्ति चेदपि यत्र युक्तिः समीचीना अस्ति सा तद् प्रबलम् अस्ति इत्यर्थः। अस्माकं पक्षे एव भाष्यकारस्य प्राबल्यम् आगतं खलु। तदर्थं धिन्विक्रम्यो रचा इति एकं ज्ञापकं प्रदर्श्य अत्र स्वीकर्तव्यं। सः सूत्रकार एव एतादृशीं व्यवस्थां दर्शयति। ऋषिग्रहणेन यत्र विकल्पं वदन् स्वयं सूत्रकारः किं शिक्षयति? ऋषीणां नामोच्चारणं कृत्वा यत् कार्यं विधीयते तत् कार्यं विकल्पेन ग्राह्यं, मम मतं नास्ति इति। यदा अत्रैव ऋष्यन्तरम् अत्र भाषते चेत् अत्र स एव न्यायः अत्रापि प्रवृत्तः खलु। सः एकस्मिन् अंशे विकल्पदोषः आगतः। विकल्पश्च अष्टदोषदुष्टः इति मीमांसकाः वदन्ति। विकल्पः सर्वदा वारणीयः। विकल्प अनचिजा इत्यादौ विकल्पः स्वीक्रियते इति न चिन्तनीयं।
तदत्यन्तम् अगत्या स्वीक्रियते अस्माभिः विकल्पः इति उच्यते खलु अतएव वा शब्दः अन्यतरस्यामिति शब्दः इति प्रयोगं कृत्वा क्रियते सति सम्भवे विकल्पो वारणीयः विकल्पवारणार्थमेव अयं प्रयासः इति कृत्वा यदा व्याख्यातुः नागेशः खलु भाष्याशयं सम्यक् जानाति इति कृत्वा मम अभिप्रायः अन्यः दीक्षितस्य अभिप्रायः अन्यश्चेत् तथा स्वारस्यकं न भवति इति कृत्वा दीक्षितस्यापि अयमेव अभिप्रायः इति उच्यते चेत् ऐकमत्यं भवति इति पुनः दीक्षितः नागमिष्यति दीक्षितः मम अभिप्रायः सः नास्ति इति वक्तुं सः नागच्छति खलु अतः सः तद्धैर्यमस्ति इति कृत्वा दीक्षितस्यापि अयमेव अभिप्रायः तद् उक्तं खलु मया मारिषादप्रतिष्ठान्त्वम् इत्यस्य शब्दस्य सामर्थ्यं भवतां कथने तदा प्रतिपादने तादृशं सामर्थ्यमस्ति मूलोक्तपन्तेरपि अयमेव अर्थः इति भवता वक्तुं शक्यते मूलकारस्यापि अयमेव अभिप्रायः इति हठं करोति हठं वा युक्तिं वा प्रदर्शयति चेत् भवता वारयितुं न शक्यते इति कृत्वा मदीयः अभिप्रायः दीक्षितस्य च अभिप्रायः अन्यो नास्ति इति मम तत्र स्वारस्यमपि भाति कुतः स्वयं शेखरग्रन्थं निर्माय शब्दरत्नग्रन्थं किमर्थं लिखति इत्युक्तौ मनोरमापि स्वपक्षे आनेया इत्येव चिन्तयति अत एव इमं ग्रन्थम् अतः स्वकीय आलोचनां सर्वां मनोरमाकारस्य उपरि पातयित्वा मनोरमापङ्क्तितः अपि अयमर्थम् आनयति इति कृत्वा पङ्क्तियोजनायां क्लेशः वस्तुतः पृथक् पृथक् अनयोः विभागं कृत्वा मनोरमाकारस्य पक्षः अयं शब्दरत्नकारस्य पक्षः अयमिति ज्ञात्वा विचारः प्रवर्तते चेत् पङ्क्तियोजना सुलभं गच्छति अवगतं खलु शब्दरत्नं पाठयित्वा अवगतम् इति प्रश्नः कः